अथो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां नवमस्कन्धे एकादशोऽध्यायः प्रारम्भः श्रीशुक उवाच भगवान् आत्मानं आत्मनम् भगवान् आत्मानं आत्मनम् रामो उत्तमकल्पकोऽयि सर्वो देवमयं देवम् इजे अथाचार्यवान् मखै होत्रे अददाद्दिशं प्राचीं ब्रह्मणे दक्षिणां प्रभु अधर्यभि प्रत्रच्यां वा उत्तरां सामगायसा आचार्याय ददौ शेषां यावती भूस्तदन्तरा मन्नमानो इदं कृष्णं ब्रह्मणो अर्हति निष्प्रियः इत्वायं तदलङ्कारो वासोभ्याम् अवशेषितः तथा राज्ञोऽपि वैदेही सौम्यं मङ्गलावशेषितः ते तु ब्रह्मण्यदेवस्य वात्सल्यं भिक्षो संस्तुतं प्रीतः क्लिन्नो धियो तस्मै प्रत्यर्पितं बभासिरे अप्रमत्यं नस्तया किं नु भगवन् भुवनेश्वर जन्नोऽन्तर्हृदयं विश्वतमोऽहंसि सरुचिसा नमो ब्रह्मण्यदेवाय रामाय कुण्ठमेधसे उत्तमश्लोको धुर्याय न्यस्तो दण्ड्यार्पिताङ्घ्रये कदाचित् लोको जिज्ञासुर् गूढो रात्र्याम् अलक्षितः चरन् वचो अश्रिण्यद् रामो भार्याम् उद्दिश्य कस्यचित् कदाचित् लोको जिज्ञासुर् गूढो रात्र्याम् अलक्षितः चरन् वचो अश्रिण्यद् रामो भार्याम् उद्दिश्य कस्यचित् नाहं बिभर्मि तं दुष्टम् असतिं परमेश्मगां स्त्रैणो हि बिभ्रियात् सीतां रामो नाहं भजे पुनः इति लोकात् बहुमुखात् आराध्याद् असंविदः पत्या भीतेन सा त्यक्ता प्राप्ता प्राचेतसाश्रमम् अन्तर्वत्मागते काले जमौषा शुशुवे सुतौ कुशो लवो इति ख्यातौ तयोश्चक्रे क्रियामुनिः अङ्गोदश्चित्रोकेतुश्च लक्षणस्वात्मजौ श्रुतौ तक्षः पुष्कलो इत्यास्तां भरतस्य महीपते सुबाहु सुतोसेनस्य सत्नुघ्नस्य बभूवतु गन्धर्वानकटीशो जघ्ने भरतो विजये दिशां तदीयो धनुमानीयो सर्वं राज्ञे नवेदयत् सत्नुघ्नश्च मधः पुत्रं लवणं नाम राक्षसं हत्वा मधुवने चक्रे मथुरां नाम वैपुरीं मुनौ निक्षिप्पो तनयौ सीता भर्ता विभासिता धायन्ति रामचरणौ विवरं प्रविवेशः तश्रुत्वा भगवान् राम रुन्धन्नोऽपि धिया शुचः स्मरं तस्या गुणांस्तांस्तान् नाशकनद् हन्तुम् ईश्वर तत्सुत्या भगवान् राम रुन्धन्नोऽपि धिया शुचः स्मरं तस्या गुणांस्तांस्तान् नाशकनद् द्रोद्धुम् ईश्वरः स्त्रीपुंप्रसङ्गो एतादृक् सर्वत्रोत्रासोमावह
अपि ईश्वरानां किमतो ग्रामस्य गृहोचेतसः ततो ऊर्ध्वं ब्रह्मचर्यं धारयन् अजुहत् प्रभो त्रयो दशाब्दोसाहस्रम् अग्निहोत्रम् अखण्डितं स्मरतां हृदि विन्यस्य विध्यं दण्डोको कण्टकै स्वपादो पल्लवं रामो आत्मज्योतिरगात्ततः नेदं जसो रघुपतिः शूरो जाचायत्तो लीला तनुरधिको सम्मो विमुक्तो धामः नेदं जसो रघुपतिः शूरो जाचायत्तो लीला तनुरधिको सम्मो विमुक्तो धामनः रक्षो वधो जलोधिबन्धनम् अस्त्रो पूगै किं तस्यो शत्रुहनने कृपयोः सहाय कपयोः सहायः जस्यामलं नृपो सदसु जसो अधुनापि गायन्ति अघग्नो मृषयो दृग्भेन्द्रोपट्रं तन्याकपालो वसुपालो किरीटो जुष्टो पादाम्बुजं रघुपतिं शरणं प्रपद्ये स जयि स्पृष्टो अभिदृष्टो वा संविष्टो अनुगतो अपि वा कोशोलास्ते यजुः स्थानं यत्रो गच्छन्ति योगिनः पुरुषो रामचरितं श्रवणे रूपो धारयन् अनृशंसो परो राजन् कर्म बन्धैर्विमुच्यते श्रीराजोवाच कथं स भगवान् राम भातृनो वास्मयमात्मनः तस्मिनो वा ते अन्नवर्तन्त प्रजाः पौराश्च ईश्वरे शिवद्राणि वाच अथा अदिशत् दिग्विजयी भातृं श्रीभुवनेश्वरः आत्मानं दर्शयन् सानां श्वानं पुरीं मोक्षतु सानुगः आसिक्तो मार्गं गन्धोदयी करीणां मदोषीकरै स्वामिनः प्राप्तम् आलोक्यो मत्याम्बा सुतरामिव प्रासादगोपुरसभा चैत्योद्देवो गृहादिषु विन्यस्तो हेमकलशै पतकाभिश्च मण्डितान् पूवै सभृन्त्वै रम्भाभिपट्टिकाभिसुवाससम् आदर्शैरंशुकै स्रग्भिः कृतो कौतुकतोरणं तमुपेयुस्तत्र तत्रो पौरा अर्हणपानयोः आशीषो जुजुजोर्देवो पाहि मां प्राक्तयोद्धृताम् ततो प्रजा भिक्षो पतिं चिरागतं दिर्दीक्षयोत्सिष्टो गृहा स्त्रियो नरः आरुज्यो हरमानि अरविन्दलोचनम् अतृप्तनेत्रः कुसुमै रवाकिरन् अथो प्रविष्टः स गृहं जुष्टं स्वै पूर्वो राजवी अनन्ताखिलो कोशाज्यम् अनोघोर्रूपो परिच्छदम् विद्रुमोडम्बरोद्धारै विद्रुमोडम्बरोद्धारैर्वैदुर्यः स्तम्भोपङ्क्तिभिः स्थलैर्मारोकतै स्वच्छैर्भ्राजस्फटिको भित्तिभिः चित्तस्रग्भिः पट्टिकाभिर्वासो मणिगणांशुकै मुक्ताफलैश्चित् उल्लासै मुक्ताफलिश्चित् उल्लासै कान्तो कामोपोपत्तिभिः धूपो दीपै सुरोभिर्मण्डितं पुष्पमण्डनै स्त्रीपुंभिः शूरो शङ्कासैर्जुष्टं भूषणभूषणै तस्मिन् स भगवान् रामः प्रियाया स्निग्धोष्टया तस्मिन् स भगवान् रामः प्रियाया स्निग्धोष्टया
रे मे स्वारामाधि राणाम मृषभो सीतया किलो तस्मिन् स भगवानो राम प्रियाया स्निग्धेष्टया रे मे स्वारामो धीराणाम मृषभ सीतया किलो बभूजे च यथा कालम कामानो धर्मम अपीड़यन वर्षो पुगानो बहूनो नैनम अबोधताघ्री पल्लव तस्मिन् स भगवान रामः प्रियाया स्निग्धेष्टया रे मे साराम धीराणाम मृषभ सीतया किल भुभुजे च यथा कालम कामानो धर्मम अपीड़यन वर्षो पुगान बहूनो नृणाम अबोधाताघ्री पल्लव इति श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां नवमस्कन्धे रामचरितं नाम एकादशोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां नवमस्कन्धे द्वादशोऽध्यायः प्रारम्भः। श्री सुक उवाच कुशस्य चातिथिस्तस्मात् निषोधस्तत्सुतो नवः पुण्डरीक अथो तत्पुत्रः क्षेम धन्याभवत्ततः देवानीकहस्ततो अनीह पारियात्रो अतो तत्सुतः ततो बलस्थलस्तस्मात् वज्रो नाभो अर्को संभवः स्वगणस्तत्सुतः तस्माद् विधृतिश्चाभवत्सुतः ततो हिरण्यनाभोरभूत् ततो हिरण्यनाभ अभूत् योगाचार्यस्तु जैमिने शिष्यः कौशल्यो आध्यात्म जाग्यो बल्को अद्धगाज्जतः योगं महोदयो ऋषिर् हृदयो ग्रंथि भेदकं पुष्पो हिरण्यो नाभस्य ध्रुवो सन्धिस्ततो अभवत् सुदर्शनो अथाग्नि वर्णो शीघ्रहस्तस्य मरुहुसुतः सो असौ आस्ते योगो सिद्धः कलापगामम् आस्थितः कलेरन्ते सूर्यवंशं नष्टं भावयिता पुनः तस्मात् प्रशुश्रुतस्तस्यो सन्धिः तस्यापि अमर्षणः महाश्वांस्तत्सुतस्तस्मात् विश्वबाहु रजायत ततः प्रसेनजीत तस्मात् तक्षको भविता पुनः ततो बृहद्बलो यस्तु पित्रा मे समरे हतः एते हि इक्षाकु भूपाला उतीतः श्रेण्यान आगतान बृहद्बलस्सो भविता पुत्रो नाम्ना बृहद्रणः उरुक्रियः श्रुतस्तस्यो वत्सो वृद्धो भविष्यति प्रतिब्बोमोस्ततो भानु दीबाको बहिनी पतिः सहोदेवस्ततो वीरो बृहद्वश्यो अथो भानुमानो प्रतीकाशो भानुमतः सुप्रतीको अथो तत्सुतः भविता मरुदेव अथो सुनक्षत्रो अथो पुष्करः तस्यान्तरिक्षस्तत्पुत्रः सूतोपहस्तत् बृहद्राजस्तु तस्यापि बर्हिस्तस्मात् कृतञ्जयोः रनञ्जयस्तस्य सूतः सञ्जयो भविता ततः तस्माच्छाख्यो अथो शुद्धोदो लंगोलस्तत्सुतः श्रुतः ततो प्रसेनजीत तस्मात् क्षुद्रोको भविता ततः रणको भविता तस्मात् शूरथस्तनयस्ततो सुमित्रो नामो निष्ठान्तो एते बार्हो बार्होत्बलान्नयः एते बार्होत्बलान्नयः इक्षाकूनामयं वंशो सुमित्रान्तो भविष्यति यतोस्तं प्राप्पो राजानं संस्थां
प्राप्ति वही कलौ इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्षा नवम स्कंदे श्री राम वंशानुकीर्तनम द्वादश अध्याय समाप्तः। अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्षा नवम स्कंदे त्रयोदश अध्याय प्रारंभः। शिशुकुवाच निमीरीक्षाकूतनयो वसिष्ठं अवृतो वृत्तिजं आरभ्य शत्रं सोपि आहु शक्रेण प्राग्वीतो अस्मिभ। शिशुकुवाच निमीरीक्षाकूतनयो वसिष्ठं अवृतं वृत्तिजं आरभ्य शत्रं सोपि आहु शक्रेण प्राग्वीतो अस्मिभो त्वं निर्वित्वा गमिष्यामि तावत् मां प्रतिपालयो। तुषीम आशीद गृहपति सोपि इंद्रस्याकरोत् मखम निमिश्चलमिदं विद्वानो सत्यम आरोभतात्मवानो ऋत्तिगभीरपरै स्तावत् नागमत् जावता गुरुः शिष्यो व्यतिक्रमं भिक्षो त्वं निर्वित्वागतो गुरुः अब अशपत् पततात देहो निमिहि पंडितमानिनः निमिहि प्रतिददौशापम् गुरवे अधर्मवर्तिने तौपि पततात देहो लोभाद्धर्मम् अजानतः इति उत्ससर्जो स्वं देहं निमि राद्धात्तो कोविदः। मित्रा भरुनयोर् यज्ञे उर्वश्यां प्रपितामह गंधो वस्तुषु तद्देहं निधायो मुनिषत्तमः समाप्ते शत्रो यागे च देवानुचूष समागतानो गंधो वस्तुषु तद्देहं निधायो मुनिषत्तमः समाप्ते शत्रो यागे च देवानुचु समागतानो राज्ञो जीवतु देहो अयम् प्रसन्या प्रभवो यदि तथेति उक्ते निमिः प्राहु मा भूत मे देहोबंधनम जस्सो योगम न वंचन्ति वियोगो भयकातरः भजन्ति चरणाम्बोजम् मुनयो हरिमेदस देहम न अवो रुरुत्से अहम दुःखो शोको भयावहम सर्वत्राश्यो यतो मृत्युर् मत्स्यानाम उदके यथा देवा उचु विदेहो उष्यतां कामं लोचनेषु शरीरिणां उन्मेषो निमिषाभ्यां लक्षितो आध्यात्मो संस्थितः अराजको भयं नृणां मन्नमाना महर्षयोः देहं ममन्तु स्तः निमिः कुमारो समजायत जन्मना जनको सो अभूत वैदेहस्तु विदेहज मैथिलो मथनाज्जातो मिथिलाजेन निर्मिता तस्माद् उदाबसुस्तस्यो पुत्रो अभूत नंदीवर्धनः ततो शुकेतुः तस्यापि देवरातु महीपते तस्माद् बृहद्रथो तस्यो महावीर्यः सुधृतेर धृष्टो केतु वै हर्यस्यो अथो मरुहस्ततः मरह प्रतिपोकः तस्माद् जातः कृतोरथो यतः देवमीळहस्तस्य पुत्रो विश्रुतो अथो महाधृतिः कृति रातः ततः तस्माद् महारामो च तत्सुतः कृति रातः ततःस्तस्माद् महारामो च तत्सुतः शरणो रोमा सुतःस्तस्यो हर्षरोमा भजायत ततः शिरोद्धजो यज्ञे यज्ञार्थं कर्षतो महिम सीता शिराग्रतो याता तस्मात् शिरोद्धजश्रितः
कुशध्वजस्तस्यो पुत्रस्ततो धर्मध्वजो निपः धर्मध्वजस्य द्वौ पुत्रौ कृतध्वजो मितध्वजौ कृतध्वजात् केशिध्वजः खण्डीकस्तु मितध्वजात् कृतध्वजस्सुतो राजन्नात्मो विद्याविशारदः खाण्डिक्यो कर्मो तत्त्वज्ञो भीतः केशिध्वजाद्रुतः भानुमांस्तस्यो पुत्रो अभुच्छतद्दुम्नस्ततो तत्सुतः भानुमांस्तस्यो पुत्रो अभुच्छतद्दुम्नस्तु तत्सुतः शुचिस्तु तनयस्तस्मात् सनद्राजः सुतो अभवद् ऊर्ध्वकेतुः सनग्राजाद् अजो अथो पुरोजित्सुतः अरिष्ठो नेमिः तस्यापि श्रुतायुस्तत्सुपार्शकः ततः ततश्चित्रो रथो यस्यो खेमाधीर्मिथिलाधिपः तस्माद् समोरतःस्तस्यो श्रुतः सत्तो रथस्ततः आशीद् उपोगुरुस्तस्माद् उपो गुप्तो अग्निसंभवः भस्मानन्तो अथो तत्पुत्रो जुजुधो यत् सुभाषणः श्रुतःस्ततो भस्मानन्त अथो तत्पुत्रो जुजुधो यत् सुभाषणः श्रुतस्ततो जयोस्तस्माद् विजयो अस्माद्धृतः सुतः शुनकस्तत्सुतो यज्ञे वीतोऽभ्यो धृतिस्ततः बहुलाशो धृतेस्तस्यो कृतिरस्यो महाबशी एते वै मैथिलराजन् नात्मो विद्याविशारदः योगेश्वरो प्रसादेन दन्दैर्मुक्ता गृहेषुऽपि इति श्रीमद्भागवत महाप्रभु परमहंससंहितायां वैयासिकचन्नवमस्कन्दे सूर्योवंशवर्णनं नाम त्रयोदशोऽध्यायः समाप्तः। अतः श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिकां नवमे स्कन्धे चतुर्दशोऽध्यायः प्रारम्भः। शिशुकुवाच अथातः श्रेयतां राजन् पंशो सोमस्य पावनः यस्मिन् नैलादयो भूपः कीर्तन्ते पुण्यकीर्तयोः सहस्रशिरसः पुंसो नाभी ह्रदो सरोरुहत् यातो शासित् श्रुतो धातु रात्रिः पितृशमो गुणैः तस्यो दृग्भो अभवत्पुत्रः सोमो अमृतमयः किल तस्यो दृग्भो अभवत्पुत्रः सोमो अमृतमयः किल विप्रौषधि उडुगणानां ब्रह्मणा कल्पितः पतिः सो अजयद्राज सुयेन विजित्तो भुवनत्रयं पत्नीं बृहस्पतिर्दर्पात् द्वारं नाम अहरद्बलात् यदा स देवो गुरुना जाचितो अभिघ्नसंमदात् न त्यजत् तत्कृते यज्ञे सूरदानवो विग्रह शुक्रो बृहस्पतिर्दोषात् अग्रहित सा शूरोरूपमो हरो गुरुसुतं स्नेहात् सर्वो भूतो गणावृतः सर्वदेवगणोपेतो महेन्द्रो गुरुम् अन्नयात् सुरासुरो विनाशो अभूत् समरः स्तारकामयोः निवेदितो अथाङ्गिरसा सोमं निर्भत्सो विश्वकृत् तारं सभर्ति प्रयच्छत् अन्तोवर्तिं
वैत्पति त्याजो त्याजासु दुष्पर्गे मत्क्षेत्राद मत्क्षेत्रादाहितं परि नाहं त्वं भस्मस्वात् कुर्याम स्त्रियं शांतानिको अशति तत्याजो विडिताताडा कुमारं कनकप्रभं स्पृहां अंगीरसश्चक्रे कुमारे सोम एवच ममायं न तव इति उच्चैस्तवस्मिन् विवादमानयो ममायं न तव इति उच्चैस्तस्मिन् विवादमानयो प्रपच्छुर् मुनयो देवा नोवाचो नोवाचे विडिता नोवाचे विडिता तुषा कुमारो मातरं प्राहु कुपीतो अलीको लज्जया किं नो वचसि असद्वृत्ते आत्मावद्यं वदासु मे ब्रह्मातं रहो आहुयो समो प्राक्षित च शांतयन् समस्सो एत्याहो सनकै सोमस्तत्तावत् अग्रहित तस्यात्मो जोने रक्षित बुधो इत्वाभिधाम निपो बुद्ध्या गंभीरया जेनो पुत्रेणा पोडु रान्मोदम बुद्ध्या गंभीरया जेनो पुत्रेणा पोडु रान्मोदम ततो पुरुरवा यज्ञे इलायम ज उदाहृतः तस्सो रूपो उदार्यो शीलो द्रवीण विक्रमान् श्रुतोर्वशी इंद्रभवने गियो मानानु सुरर्षिना तदंतिकम् उपेयायो देवी स्मरो सरार्दिता मित्रावरुणयो शापाद अपन्या नरो लोकतां निशम्यो पुरोश्रेष्ठं कंदर्पमीव रूपिणां धृति विष्टभो ललना उपतस्ते तदंतिके सत्वं विलक्ष्यो नृपोतिर हर्षनोत्फुल्लो लोचनः उवाच सक्ष्णया वाच देवीं हृष्टो तनुरुह से राजुवाच स्वागतं ते वरारोहे अश्यतां करवाम किं सं ब्रह्मशो मया साकं रतिर्नौ शाश्वती समः उर्वशीवाच कश्यास्त्वयि न सज्जेतमनो दृष्टिश्च सुन्दर तदङ्ग्यान्तरो माश्याद्दो चाब्बतेह रिरंसया एतौ उरणकौ राजन् नाश्यौ रक्षस्य मानद संग्रंसे भवता साकं श्लाघ्यो स्त्रीणां बरहस्वितः घृतं मे वीरो भक्ष्यं शत नेक्षे त्वा अन्नत्र मैथुनात् घृतं मे वीरो भक्ष्यं शत नेक्षे त्वा अन्नत्रो मैथुनात् विवाससं तत्तथेति प्रतिपेदे महामनः अहो रूपम अहो भावो नरो लोक विमोहनम को न सेवेत मनुजो देवीं त्वं स्वयमागतं तया स पुरुषो श्रेष्ठो रमयन्ता यथार्हतो रेमे सूरो विहारेषु कामं चैत्रो रथादिषु रमो मानः स्तया देव्या पद्मो किञ्जल्कगन्धया त्वं तन्मुखामोदो मूषितो मुमुदे अर्हो गणानो बहून अपश्यन् उर्वशीम् इन्द्रो गन्धर्वान् समोचोदयत् उर्वशीरहितं मज्जो मह्यमास्थानं नातिशोवते त उपेत्तो महारात्रे तमसि प्रत्युपस्थिते उर्वश्या उरनौ जहुर्न्यास्तौ राजनी जायया निशम्याक्रन्दितं देवी पुत्रयोर्नियमानयोः हतास्मि अहं कुनाथेन न पुंसा वीरमानिना यद् विश्रम्भात् अहं नष्टा हृतापत्या च दस्युभिः यः शेते निशि
संत्रस्तो जतानारिदिवापमानो इति बाकसायकैर वेदः प्रतो प्रतोद्वैरिवो कुञ्जर निशि निस्त्रिंशं मादायो विवस्त्रो अभयद् रुषा अभद् विवस्त्रो अभद्रवतृषा ते विसृज्य उरणौ तत्रो बाद्योत्तस्ततो स्म विद्युतः ते विसृज्य उरणौ तत्रो बद्धोतो बद्धोतः स्म विद्युतः आदायो मेषौ आयन्तं नग्नम् ऐच्छोतु सापतिं वैलो यो विषयने जायो मानो अपश्यन् विमना इवो तच्चित्तो विक्लवः शोचन् बभ्रानुमत्तो महन्महिं वैलो योऽपि शयने जायम् अपश्यनो विमना इव तच्चित्तो विक्लवः शोचन् बभ्रानुमत्तो वद्महिं बभ्रामोन्मत्तो वद्महिं स त्वां भिक्षो कुरुक्षेत्रे सरसत्याञ्च तत्सखी पञ्चो प्रहिष्टो वदनो प्राहो सुक्तं पुरुरवः अहो जाये तिष्ठ तिष्ठ घोरेण त्यक्तुमर्हसि मां त्वम् अद्यापि अनिवृत्तो वचांसि कृपणो कृप कृणोवा कृणोवावहि अहो जाये तिष्ठ तिष्ठ घोरेण त्यक्तुमर्हसि अहो जाये तिष्ठ तिष्ठ घोरेण त्यक्तुमर्हसि मां त्वम् अद्यापि अनिवृत्तो वचांसि कृणोवावहि सुदेहो अयम् सुदेहो अयम् पतति अत्र देवी दूरं हृतस्तया खद्यन्तेनं ब्रीका गृध्यास्त्वत् प्रसादस्यो नाकं नास्पदं सुदेहो अयम् पतति अत्र देवी दूरं हृतस्तया खादन्तेनं ब्रीका गृध्यास्तत् प्रसादत् अश्यो नास्पदम् उर्वशिवाच मा मृथा पुरुषो ओषि त्वं मास्मो त्वाद् उर्विका इमे कापि सक्षं न वै स्त्रीणां मृकानां हृदयं यथा स्त्रियो हि अकुरुणः क्रूरा दुर्मर्षा प्रियो साहसा घ्रन्ति अल्पार्थी ओपि विश्रब्धं पतिं भातरम् अपि उत विधायालीको विश्रम्भो मग्नेषु त्यक्तो सौहृदः नवं नवम् अभिप्सन्तः पुंश्चल्यस्वैरोवृत्तयोः संवत्सरान्ते हि भवानेको रात्रं महेश्वर रंसति अपत्वानि च ते भविष्यन्ति अपराणि भो अन्तर्वत्मिम् उपालक्ष्यो देवीं सप्रजजौ पुरीं पुनस्तत्र गतो अवदान्ते उर्वशीं विदोम्मातरम् उपलभ्य मुदा युक्तः समुवासो तया निशाम् अथैवाम् उर्वशी प्राहु कृपणं विरहातुरं गन्धर्वानुपोधावे मां स्तुभ्यां दास्यन्ति माम् इति तस्यो संस्तुवतः स्तुष्टा अग्निस्थालिं ददूर्निपो उर्वशीं मन्नो मानस्त्वं सो अबुद्धतो चरणो वने स्थालिन्यासो वने गत्वा गृहान अध्यायतो निशि तितायं संप्रवृत्त्वायं मनसि त्रयी अवर्तत स्थालिस्थानं गतो असत्यं समीर्गर्भं विलक्षोस तेन दे अरणी कृत्वा उर्वशी लोककामया उर्वशीं मन्त्रतो धारयन् अधरारणि उत्तराम् आत्मनम् उभयो मध्ये यत्त्वत् प्रजननं प्रभु
tasyo nirmanthanat jato jato veda vibhavasuhu tarya sa vidya ragya putratte kalpito strivit tena ajato jagyeso bhagavantam adakshayam urvoshi lokam anvichan sarvadevamayam harim eko eva pura veda pranavaho sarvo vangmayo devo narayana nanyo eko agnirvarno evacha pururavasho evashit trayi tetamukhe nipo agnina prajaya raja lokam gandharvam me shivano iti simad bhagavad mahapurane paramahansa sanghitayam vyasakcha navamaskande ओइलो पाख्यानम नाम चतुर्दशो अध्यायः समाप्तः। अथो श्रीमद् भागवत महापुराणे परमहंसं संहितायां वैयासिक्यां नवमस्कन्धे पञ्चदशो अध्यायः प्रारम्भः। श्री भद्राय निर्वाच ओइलस्य च उर्वशी गर्भात् षडासन आत्मजा निपो आयुः श्रुतायुः सत्तायुः रयो अथो वयो जयोः श्रुतायोर् वसुमानपुत्रः सत्तायश्च श्रुतांजयोः रयस्य श्रुतो एकस्य जयस्य तनयो अमितः भीमस्तु विजयश्वाथो कांचनो होत्रकोस्ततः तस्यो जन्नो सुतो गंग्याम गंडुसीकृत्व यो अपिबत् यन्नस्तु पुरुहोस्तस्याथो बालकश्चात्मजो अजकः ततः कुशः कुशस्वापि कुशाम्बुस्तनयो वसुः कुशो नाभस्यो चत्यारो गांधीरासीद् कुशाम्बुजः तस्यो सत्योवतीं कन्यां रीचिको अजाचत द्विजः वरं विश्री वरं विष विषदृशं वरं विषदृशं मत्वा गाधीर्भार्गवम् अबभृत् एकतः श्यामो कर्णां हयानं चन्दोवर्चसां सहस्रं दीयतां शुल्कं कन्नाया कुशिकावयम् इत्युक्तस्तन्मतं ज्ञात्वा गतः स वरुणान्तिकम् आनीयो दत्त्या तानो अश्यानुपि उपोयेमि वराननं स ऋषिः प्रार्थितो पत्न्या श्वश्राश्चापत्तकां मया श्रपयित्वो स श्रपयुत् उभयोर्मन्त्रैश्चरुं स्नातुं गतो मुनिः तावत् सत्त्ववती मात्रा सचरुं जाचिता सती श्रेष्ठं मत्या अनया जच्छत् मात्रे मातुर् अदत् स्वयं तद्विदित्वा मुनिः प्राहोपत्नीं कष्टम् अकारषि घोरो दण्डधरो पुत्रो भ्राता ते ब्रह्मवित्तम प्रसादितः सत्यवत्या मैवं भुरीति भार्गव अथो तर्हि भवेत् पौत्रो जमदग्निस्ततो अभवत् सा चाभूत् सुमहत्पुण्या कौशिकी लोकपावनी रेणः सूतां रेणुकां वै जमदग्नि रुबाहजां तस्यां वै भार्गवो ऋषेः सूता वसुमदादयुः जवीयानो यज्ञ एतेषां रामो इत्वाभि विमश्रुतः तस्यां वै तस्याम्बै भार्गवो ऋषेः सूता वसुमदादयोः जवीयान यज्ञ एतेषां रामो इत्ताभिविश्रुतः जमाहुर्वासुदेवांशं हैहयानं कुलान्तकं त्रिसप्तो कृतो य इमां चक्रे निक्षत्रियां महिम् दीप्तं खत्रं भुवो भारं अब्रह्मण्यं मनीनस अनीनशत् दीप्तं खत्रं भुवो भारं अब्रह्मण्यं
मनीनशत रजहस्तमो ब्रीतम अहानन फल्गुनि अपि कृते अंहसी। श्री राजोवाच किं तदह तद अंहो श्रीराजोवाच किं तद अंहो भगवतो राजन्नैरजितात्मभिः। श्रीराजोवाच किं तद अंहो भगवतो राजन्नैरजितात्मभिः कृतं येन कुलं नष्टं क्षत्रियाणाम् अभिघ्नशः। श्रीभद्राणुवाच हैहायो नाम अधिपति अर्जुन क्षत्रियोर्षव दत्यं नारायणांशांशं माराध्यो परिकर्मभिः बहूनो दशशतं लेभे दुर्धर्षत्वं त्वरा तमरातिषु अव्याहतेन्द्रियो यः श्रीतेयो वीर्यो यशो बलम्। श्रीभद्राणुवाच हैहयानामधिपति श्रीभद्राणुवाच हैहयानामधिपतिरर्जुनः क्षत्रियोर्षव दत्यं नारायणांशांसम् आराध्यो परिकर्मभिः बहूनो दशोशतं लेवे दुर्धर्षत्वतमरातिषु अव्याहतेन्द्रियो यः श्रीतेयो वीर्यो यशो बलं योगेश्वरत्वम् ऐश्वर्यं गुणा यत्रानिमादयुः चचारव्याहतो गतिर्लोकेषु पवनो यथा स्त्रीरत्नैरावृतः किरणरेवाम्बसी मदोत्कटः वैजयन्तीं सहस्रजं बिभ्रद् रुरोधो सरितं भुजै प्लावितं स्वशिबिरं प्रतिस्रोतोः सरिज्जलै नामृषत् तस्यो तद्वीर्यं वीर्यं वीरो मानि दशानन गृहीतो लीलया स्त्रीणां समक्षं कृतकल्विषा महिष्मत्यां संरुद्ध्यो मुक्तो येनो कपिर्यथा स इकोदातुमिगयां विचरन् बिजने वने यदृच्छयाश्रमपदं जमोदग्निरुपाविशत् तस्मै स नरो देवायो मुनि अर्हनो मारहत् स संयामत्तो बाहायो हविस्मत्या तपोधनः स वै रत्नस्तु तद्दृष्ट्वा आत्मैश्वर्याति सायनं तन्याद्रियताग्निहोत्रां स्वाभिलाषो सहैहयः हविर्धानि मृषेर्दर्पात् नरानो हर्तुम् अचोदयत् ते च महिष्मतिं निन्युः सवत्स्यां क्रन्दतीं बलात् अथो राजोनि निर्जाते रामो आश्रममागतः श्रुत्या तत् तस्यो दौरात्वं चुक्रधाहि रीव आहतः घोरम् अदायो परशुं सतूर्णं वर्मो कार्मुकम् अन्योधावत् दुर्मशो मृगन्द इव जूथपं तम् आपतन्तं भृगुवर्यम् ओजसा धनुर्धरं बाणोपरश्वधायुधं वैनेयश्चर्माम्बरम् अर्को धामभिर्युतं जटाभिर्ददृशे पुरीं विशान अचोदयत् हस्ति रथाश्वपत्तिभिर्गदासी बानरिष्टि शतघ्नि शतोशक्तिभिः अक्षौहिणी सप्तो दशातिभीषणास्ता राम एको भगवान् अशोदयत् यतो असौ प्रहरत् परशधो मनो अनिलौयः परचक्रसूदनः ततः स्ततो
ततोहस्ततो छिन्नो भुजोरु कंदरा निपेतु उर्वाम निपेतुरुर उर्वाम हतो शूतो बाहना दृष्ट्वा स सैन्यम रुधिरौघो कर्दमी रणाजिरे रामो कुठार सायकै विविघ्न वर्मो ध्वजश्चापो विग्रहम निपातितम हैहयो आपद आपतदृशा अथार्जुन पंचशतीषु बाहुवीर धनुषु बाणं युगपत् ससंदधि रामायु रामो अस्तो भृतां समग्रही समग्रणी रामायु राम अस्तो भृतां समग्रणी स्थानेको धन्येषु भीरच्छिनत् समं ततहु सहस्तै रचलानो मृधे अंग्रिपानो उत्क्षिप्पो वेगाद अभिधावतो युधि भुजानो कुठारेनो कठोरे नेमिना चिच्छेद रामः प्रशभं त्वहेतु अहेरिव कृत्वबाहो शिरहस्तस्यो गिरेः सिंहो मेव अहरत् हते हते पितरि तत्पुत्राः हते पितरि तत्पुत्रा अजूतं दुद्रुवुर्भयात् अग्निहोत्रिम उपावृत्तो संवस्वां संवस्यां परवीरहा समूपित्वा श्रमं पित्रे परिक्लिष्टां समर्पयत् सकर्मो तत्कृतं रामः पित्रे भातृव्य एव च वर्णयामास तत्सुत्या जमदग्निरभाषत रामो रामो महाबाहो भगवान् पापम् अकार्षित् अवदित् नरो देवं यत् सर्वदेवमयं वृथा वयं हि ब्राह्मणाः स्तातु क्षमयार्हन् त्वं गतः जयालोको गुरुर्देव पारो मेष्टम् अगात्पदं क्षमया रोचते लक्षीर्ब्राह्मी शौरी यथा प्रभा क्षमीनाम् आशु भगवान् तुष्यति हरीरीश्वरः राज्ञो मूर्धाभिषिक्तस्यो वधो ब्रह्मो बधाद्गुरु तीर्थो संसेवयाश्चाङ्गो जहि अङ्गाच्युतचेतनः इति श्रीमद्भागवतं महापुराणे परमहंससंहितायां वैयासिक्यां नवमस्कन्दे परशुरामचरिते पञ्चोदशोऽध्यायः समाप्तः अथो श्रीमद्भागवतं महापुराणे परमहंससंहितायां वैयासिक्यां नवमस्कन्दे षोडशोऽध्यायः प्रारम्भः श्रीसुकुवाच पित्रोपो शिक्षितो रामः स्तथेति गुरुनन्दनो संवत्सरं तीर्थोचार्यां चरिताश्रमं माब्रजत् कदाचित् रेणुका जाता गङ्गायां पद्ममालिनं गन्धर्वराजन् किरन्तम् अप्सरोभिरपश्यतो विलक्षयन्ति किरन्तम् उदकार्थं नदीं गता होमो बेलां न स्वस्मारो किञ्चिच्चित्रो रथोस्पृहा कालात्तयं तं विलक्षो मुनेः शापविशङ्किता आगतो कलशं तस्थो पुरोधाय कृताञ्जलिः व्यभिचारं मुनिर्ज्ञात्वा पत्न्यः प्रकोपित अवबृत् घ्नातैनां पुत्रकः पापाम् इति उक्तास्ते न चक्रिरे रामः संचोदितः पित्रा भातॄणो मात्रा स्वावदित् प्रभावज्ञो मुनेः सम्यक् समाधिस्तपसस्तपोषश्च च रामः संचोदितः पित्रा भातॄणो मात्रा स्वावदित् प्रभावज्ञो मुनेः सम्यक् समाधिः तपसश्च स वरेण छन्दयामासो गृहीतः सत्योभतीषुतः ब्रवीहतानं रामो ओपि जीवितं चाश्रितिं वधे उत्तस्ति कुशोलीनो निद्राप्राय इवाञ्जसा पीतुर्विद्यांस्तपोवीर्यं रामश्चक्रे स्वहितबधं
जे अर्जुनस्य सुता राजन् स्मरन्तः स पितुर्वधम् रामो वीर्यो पराभूता लेभिरे लेभिरे शर्मो न कश्चित्। एकदा आश्रमो तो रामेश भातरी वनम गते वैरम वैरम शिशाधैश्यवो वैरम शिशा शिशाधैश्यवो लब्धच्छिद्रा उपागमन दृष्ट्वाग्नि दृष्ट्वाग्नागारो दृष्ट्वाग्नागारो आसीनम माभीषित धियम मुनिम भगवती उत्तम श्लोके जोगनुस्ते पापो निश्चयः जाचोमाना कृपोनया रामो मात्राति दारुणा प्रहज्य प्रहस्यो शिरो उत्कृतो निन्नुस्ते खत्रबंधव रेणुका दुःखो शोकार्ता निगनंत्या आत्मनम आत्मना राम रामेति ततेति विचक्रोशो उच्चकै सति तदुपश्रुतो दुरस्था हा रामेति आतो आर्तो वत्सनम तरया आश्रमम अशादो ददृशु पितरम हतम ते दुःखो रोषामर्षार्ति शोकोपेगो विमोहितः ते दुःखो रोषामर्षार्ति ते दुःखो रोषामर्तार्ति शोकोपेगो विमोहितः हा तातो साधो धर्मिष्टो त्यक्तास्मानो सर्गतो भवान् विलप्पैवं पितु विलप्पैवं पितुर्देहं निधायो भातृषु स्वयं प्रगृह्यो परशुरामः खत्रान्ताय मनो दधि गत्वा महिष्मतिं रामो ब्रह्मग्नो विहतो श्रियं तेषां स शीर्षोभि तेषां स शीर्षोभि राजनचक राजनमध्यचक्रे महागिरिं तद्रक्तेन नदीं घोरम अब्राह्मण भयावहम तद्रक्तेन नदीं घोरम अब्राह्मण भयावहम हेतुं कृत्वा पितुर्वधम खत्रेर अमंगलकारिणी निःशप्तो कृत्वा पृथिवीं कृत्वा निक्षत्रियां प्रभु समन्त पंचकी चक्रे श्रोणितो दानो ह्रदानो नभो पीतुः कायेन संधायो शीर अधायो बर्हिषि सर्वदेवमयं देवो मात्मानं अजययत्मकै पीतुः कायेन संधायो शीर अधायो बर्हिषि सर्वदेवमयं देवं आत्मानं अजयत्मकै ददौ प्राचीं दिशं होत्रे ब्रह्मणे दक्षिणां दिशं अर्धर्यवे प्रतीचिं वै उद्गात्रे उत्तरां दिशं अन्येभ्यो अवान्तरदिशः कश्यपायो च मध्यतः आर्यावर्तोम् उपद्रष्टे सदस्येभ्यो ततो परं ततश्चावभृतस्नानो विदूताशेष किल्मिषः किल्विषः सरस्वत्यां महानद्यां रेजे व्यवभ्रयीमांसुमान् ततश्चावभृतस्नानो विदूताशेष किल्विषः सरस्वत्यां महानद्यां रेजे व्यवभ्रयीमांसुमानो सदेहं जमदाग्निस्तु लब्धा संज्ञानलक्षणं ऋषीणां मण्डलेषु अभूत् सप्तमो रामपूजितः जमदाग्नोऽपि भगवान् रामः कमललोचनः अगामिन्नन्तरे राजन् वर्तयिष्यति वै बृहत् अस्ति अद्यापि महेन्द्राद्रौ नस्तदण्ड प्रशान्तधि उपगीयमानचरितः सिद्धो गन्धर्वचारणै एवं भृगुषु विश्वात्मा भगवान् हरिरीश्वर अवतीर्यो परं भारं भुवो रहणन् बहुशो निपानो गाधेरभूत् महातेया समिद्ध इव पावकः तपसा खात्रम् उत्सृज्यो जो लेभे ब्रह्मवर्चसं
विश्वामृत्वस्य चैवासन पुत्राश एको शतम निपो मध्यमस्तु मधुछंदो मधुछंदोस इवते पुत्रं कृत्वा सनु सुनोसेफं देवो रातंच भार्गवं अजिगर्तं सुतानाहु ज्येष्ठो एषो प्रकल्पतां जो वै हरिश्चंद्रमखे विक्रीतो पशुः पुरुषोपशुः स्तुत्या देवानो प्रजेशादीन मुमुचे पाशुबंधनात् जो रातो देवो जजने देवैर्गाधीषु तापसः देवो रातु इति ख्यातः सुनो सेपस्तु भार्गवः जे मधु छंदोसो ज्येष्ठा कुशलं मेनिरे न तत् अशपत् तानो मुनिः क्रुद्धो मृच्छाभवतो दुर्जनः स उवाचो मधु छंद्या स्वार्थं पञ्चाशता ततः जन्नो भवानो संजानीते तस्मिन् तिष्ठामहे वयम् ज्येष्ठं मन्तोदृशं चक्रुस्ताम् ज्येष्ठं मन्तोदृशं चक्रुस्ताम् अन्वञ्चो वयं स्म हि विश्वामित्रः सुतानाहु वीरबन्धो भविष्यतो जेमानं मे अनुगृह्णन्तु वीरबन्धम् अकर्तो माम् एषव कुशिको वीरो देवो रातः स्तमन्नितः अन्ये च अष्टो कहायितो जयोश्चक्रु मदादयोः एषव कुशिका वीरो देवो रातः स्तमन्नितः तमन्नित एषव कुशिका वीरो देवो रातः स्तमन्नित अन्ये चाष्टो कहारितो जयो क्रतु मदादयोः एवं कौशिको गोत्रस्तु विश्वामित्रैर्पृथग्विधं प्रवरान्तरम् आपन्यं तदहि चैवं प्रकल्पितम् इति श्रीमद्भागवतजी महापुराणे परमहंससंहितायां वैयासिकं नवमस्कन्दे परशुरामचरितं षोडशोऽध्यायः समाप्तः। अतो श्रीमद्भागवतजी महापुराणे परमहंससंहितायां वैयासिकं नवमस्कन्दे सप्तदशोऽध्यायः प्रारम्भः। श्रीभद्रायणी उवाच यपुरुरवशः पुत्रो आयुः स्तस्याभवनसुतः नहुषः खत्रो वृद्धश्च रजिरम्भश्च विरजमान अनेन इति राजेन्द्र श्रृणु खत्रो ब्रीधो अहन्यहम् अनेन इति राजेन्द्र श्रृणु खत्रो ब्रीधो अहन्यहम् खत्रो वृद्धो सुतस्तस्यासन् सुहोत्रोशात्मो यास्त्रयः काश्यः कुशो ग्रीत्समद् इति ग्रीष्मो मदत् अभूत् शुनकः शौनुको जसो ब्रह्मवृश्च प्रवरो मुनिः काश्यस्य काशीस्तत्पुत्रो राष्ट्रो दीर्घोतमो पिता धन्वन्तरीर्दैर्घोतमसो आयुर्वेदप्रवर्तक यज्ञो भुक् वासुदेवांश स्मृतो मात्रार्तिनाशनः तत्पुत्रः केतु मानस्यो यज्ञे भीमरथस्ततः दिवो दासो दुमांस्तस्माद् प्रतर्दन इति श्रितः स एव शत्रुजित् वत्सो ऋतध्वज इति रीतः तथा कुवलयास्येति प्रक्तो अलर्कादयस्ततः षष्टिं वर्षो शतानि च नालर्काद् अपरो राजन् भुभुजे मेदिनीं जुबा जलार्कात् सन्ततिः तस्मात् सुनीथो अथो निकेतनः धर्मो केतुः सुतःस्तस्मात् सत्तो केतुरजायत धृष्टो केतुः ततःस्तस्मात् सुकुमारः क्षितीश्वरः
Biti Hotro Asho Bhargo Biti Hotro Asho Bhargo Hato Bhargo Bhumi Rabhutnipa Bhargo Bhumi Rabhutnipa Iti Me Kashayo Bhupaha Khatro Vridhvan Nayayaninaha Iti Me Kashayo Bhupaha Khatro Vridhvan Khatro Vridhvan Nayayinaha Iti Me Kashayo Bhupaha Khatro Vridhvan Nayayinaha Rambhasyo Ravasaho Putro Gumbhiras Chakriyastataha Tad Gotram Brahmavijjagye Srinu Vangsam Manenasaha Shuddhastataha Suchistasmat Chitro Chitro Kurdho Chitto Kurdhormo Sarathi Tad Gotram Brahmavijjagye Srinu Vangsam Manenasaha Shuddhastataha Suchistasmat Chitto Kurdhormo Sarathis Suchihistasmat Chitro Kurdharmo Sarathi Tataho Shantarada Jagye Krito Kritvaha Samatmavan Rajehi Pancho Satani Asano Putranam Otito Mito Ujasam Rajehi Tataho Shantarada Jagye Krito Kritva Svatmavano Rajehi Pancho Satani Asano Putranam Oti Mitoujasam Devai Abhartito Daityano Hattendrayad Dadodibam Indro Tasmai Punor Datva Grihitva Charano Rajehi Atmanam Arpayamaso Prahladadi Rasankitaha Pitari uparati putra jacho manayo no dadu Trivishtapam mahendrayo jagyo bhagano samadadu Guruna huyo mane agno balabhit tanoyano rajehe abadhit bhangshitano margatna kaschid avaseshitaha kushat pratihi khat Khatro Vridhat Sanjayo Stat Sutojayo Totoho Kritaha Kritaswapi Jagye Harjo Harsho Balo Nipa Sahodeva Hastato Hino Jayo Senastu Tatsutaha Shankriti Stasucha Jayoho Khatro Dharmo Maharataha Khatro Vridhanan Vaya Khatro Vidhan Maya Bhupa Ime Srinnatho Nahushano Iti Samad Bhagavad Gita Mahaprabhu Paramahansa Sangitayam Vaiyasiksham Navamaskande Ayur Vamsha Nama Sapto Dashodhayah Samaptah Atho Srimad Bhagavad Gita Mahaprabhu Paramahansa Sangitayam Vaiyasiksham Navamaskande Ashtadashodhayah Prarambah Sri Sukhuvacho Jatir Jajatihi Sangjati Rayati Biyoti kritihi sharime naho shashyasan indriyan nivadehina rajan naichat yatihi pitra datyam tat parinamabit yatro pravishtaha purusho atmanam na abuddhati pitori bhangshite sthanat indranya darshanat dijoi pitori bhangshite sthanat Indranya Dharshanat Dijai Prapite Ajagarat Tambai Jajati Rabhavat Nipaha Chatasrishwadishat Dikshu Bhatrino Bhrata Javiyasaha Kritodvaro Jugopu Urbim Kabbasho Brishaparabhanaho Sri Rajubacho Brahma Sir Bhagavan Kabbaho Khatro Bandushchana Hushaha Rajanyo Vipriyo Kashmad Viva
कस्माद् विवाहो प्रतिलोमिकः श्री सुकवाच एकदा दानवश्रेष्ठस्य शर्मिष्ठा नाम कन्नका सखी सहस्र संयुता गुरुपुत्रा च भामिनी देवो जान्या पुरोद्दाने पुष्पितो द्रुमसंकुले व्याचरत् कलो गीताली नलिनी पुलीने अवला ता जलाशयम् आस्वाद्य कन्या कमललोचना तीरे नश्यो दुकुलानि बिजुहुर् सिंचन्ति सिंचन्तिर्मिथ भिक्षो ब्रजन्त्यं गिरीशं सहोदिव्या वृषोस्थितं सहस उत्तीर्जो वासांसि पर्जधूर्बीडिता श्रियः शर्मिष्ठा अजानति वासो गुरुपुत्रः समव्ययात् सीयं मत्वा कुपीता देवजानिम् अवबृत् अहो निरीक्षतामस्या दास्यः कर्म हि असाम्प्रतम् अस्मद्धार्यं धितोवती सुनीवो हविरद्धरि जैरीदं जैरीदं तपसा सृष्टं मुखं पुंसः परस्सजि धार्यते जैरीह जतिः शिवः पन्था प्रदर्शितः जानो बन्दन्ति उपोत्तिष्ठन्ते लोको नाथः सुरेश्वरः भगवानोऽपि विश्वात्मा पावनः श्रीनिकेतनः वयं तत्रापि भृगवः शिष्यो अस्या न पीतासुरः वयं तत्रापि भृगवः शिष्यो अस्या न पीता असुरः अस्मद्धार्यं धृतोवती शूद्रो वेदोमिवाशोति एवं क्षिपन्ति एवं क्षिपन्तीं शर्मिष्ठा गुरुपुत्रीम् अभाषतो रुषा शशन्ति उरंगी इवो रुषा शशन्ति उरंगी इवो धर्षिता दष्टदच्छदा आत्मवृत्तम् अभिज्ञायो कथसे बहु भिक्षुकी किं न प्रतीक्षसे अस्माकं गृहानो बलिभूज यथा एवं विधि सुपौरुषै क्षिप्ताचार्य सुतां सतीं शर्मिष्ठा प्राक्षिपत्कुपे वा वासश्चादायो मन्नुना तस्यां गतायां सगृहं जजातिर्मृगयां चरन् प्राप्तो यदृच्छया कुपे जलार्थी त्वां ददर्शः दत्या समुत्तरं वाससहस्तस्यै राजा विवाससे गृहीत्वा पाणिना पाणिम् उच्चहारो दयापरः त्वं वीरं माहौशोनसि प्रेम प्रेमो निर्भरया गिरा राजं स्तया गृहीतो मे पाणिः पुरञ्जयोः हस्तोग्राहो अपरो मा भूत् गृहीतयास्तया हि मे गृहीतायस्तया हि मे एष ईशकृतो वीरसम्बन्धो नौ न पौरुषः जदीदं कूपं मग्नाय भवतु दर्शनं मम न ब्राह्मणो मे भविता हस्तग्राहो महाभुजो क्वचश्च बृहस्पत्यस्य शापाद् जम् अशपत् जम् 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 अशपं पुरा जजाति रणभिप्रेतं दैवोपोहितोस् हितमात्मनः मनस्तु तद्गतं बुद्ध्वा प्रति जग्राहो तद्वचः गते राजनि सा धीरे तत्रोस्म रुदति पितुः न वेदयत्ततः सर्वम् उक्तं शर्मिष्ठया कृतं दुर्मना भगवान् काव्यो पौरोहित्वं विगर्हयन् स्तुवन् वृत्तिञ्च कापोतिं दुहित्रा स जजौ पुरात् वृषपर्वतमज्ञायो प्रत्योनिको विवक्षितं गुरुं प्रसाय प्रसादयत् मूर्धा पादयो पतितो पथि खनार्धं मन्नूर्भा भगवान् खनार्धं मन्नूर्भगवान् शिष्यं व्यचष्टो भार्गवः कामो अस्या क्रियतां कामो अस्याः क्रियतां राजन् कामो अस्यां क्रियतां राजन् नैनान्तिक्तो मेहोत्सहे तथेति अवस्थिते प्राहु देवजानी मनोगतं
पित्रा दत्या यतो यासे सानुगा यातु मम अनु पित्रा दत्या देवो जानै सर्वेष्ठा सानुगा तदा सानं तत्कष्टं भिक्षो तदर्थस्य गौरवं देवो जानीम पर्यचत स्त्री सहस्रेण दासवत् नाहुशो नाहुशायो सुतं दत्या नाहुशायो सुतं दत्या सहो सर्वेष्ठयो उषना तमाहु राजन सर्वेष्ठां मधा तम आहुराजन सर्विष्टम अधास्तल्पे न करहिचित बिलोक्को औशोनसिम राजन सर्विष्टा सुप्रजाम कचित तमेव ब्रवे रहसि साक्षः पति मृतो सतिः राजो पुत्वार्थी तो अपत्ति धर्मंचावेक्ष धर्मविद स्मरण शुक्रो वचः काले दिष्टो मेवाभ्योपद्यत जदुंच तुर्वोशुंचैव जदुंच तुर्वोशुंचैव देवो जानी बजायत द्रुजुंचानुंच द्रुज्झनुंचानुंच पुरुंच शर्मिष्ठा वर्षो पर्वणि गर्वो संभवम मासुर्या भर्तुर्विज्ञायमाननि देवो जानि पितुर्गेहं जजो क्रोधो विमूर्छिता प्रियाम अनुगतः कामी प्रियाम अनुगतः कामी बचो भी उपोमंत्रयन् न प्रसादयितुं सेके पादो संबहना देवी शुक्रहस्तमाहु कुपितः स्त्री कामान ऋतो पुरुष त्वां जरा विशतां मंदु विरूपो करीम निनाम श्री जजातिर्वाचो अतृप्तो अस्मि अद्दो कामानं ब्रह्मन् दुहितरि स्मते व्यत्तोष्यतां व्यत्तोष्यतां यता कामं वयसायो अभिधास्यति इति लब्धो व्यवस्थानः पुत्रं ज्येष्ठम् अवोचत तदो तातो प्रतिच्छेमं जरां देहि निजं वयोः देहि निजं वयो मातामह कृतांबत्सो न तृप्तो विषयेषु अहम् वयसा भवदीयेन रंसे कतिपया समः श्री जदुर्वाचो नोत्सहे जरसास्तातुम् अन्तरा प्राप्तो यादवो अविदित्वा सुखं ग्राम्यं वैतृष्णं नैति पुरुषः तुर्वशुश्चोदितः पित्रा द्रुज्झुश्चानुश्च भारत प्रत्याश्चक्षु अधर्मज्ञा हि अनित्ये नित्यबुद्धयो अपृच्छत्तनयं पुरुं वयोसोनं गुणाधिकं न तम् अग्रजो वत्सो मां प्रत्याख्यातुमर्हसि श्रीपुरुर्वाचो को नु लोके मनुष्येन्द्रो पितुरात्मकृतः अपमानो प्रतीकर्तुं क्षमो यस्सो प्रसादात् विन्दति परम् उत्तमश्चिन्तितं कुर्यात् प्रक्तोकारी तु मद्दमः अधमो अशुद्धया कुर्याद् कर्तोर् चरितं पितुः इति प्रमोदितः पुरुः प्रत्यग्रीन्नात् जरां पितुः सोऽजोऽपि तद्वयसा कामानो यथावज्जुजुषे निपो शक्तो दीपपतिः सम्यक् पितृवत् पालयन् प्रजः यथोपजोषं विषयानो जुजुषे अव्याहतेन्द्रियः देवो जन्यापि अनुदिनं मनोवागो वस्तुभिः देवो जानि ओपि अनुदिनं मनोबागो देहो वस्तुभिः प्रियसः परमां प्रीतिम् उबाहो रहसि रह अजयत् यज्ञपुरुषं क्रोतुभिर्भुरि दक्षिणै सर्वो देववयं देवं सर्वो वेदमयं हरिं जस्मिन् इदं विरोचितं
बमनेवो जलदावलिहि नानेवो भाति नाभाति स्वप्नो माया मनोरथः तमेव हृदि विन्यस्यो वासुदेवं गुहाशयं नारायणं मनीयासं निराशिरजत् प्रभुः एवं वर्षो सहस्राणि मनः षष्ठैर् मनः सुखं विदो विदोधानो विदोधानयोपि नात्रिपत् सार्वभौमो कदिन्द्रियै इति श्रीमद्भागवजी महापुरे परमहंस संहितायां वैयासिक्यां नवमस्कन्धे जजातेर् अष्टादशोऽध्यायः समाप्तः। अथो श्रीमद्भागवजी महापुराणे परमहंस संहितायां वैयासिक्यां नवमस्कन्धे एकोनविंशोऽध्यायः प्रारम्भः। शिशुक उवाच स इत्थं माचरन् कामान् स्त्रैणो उपहन्यो वोमात्मनः बुद्ध्वा प्रियावि निर्विण्यो गाथामेताम् अगायत श्रृणु भार्गोवि अमुं गाथं मद्विधाचरितं भुवि धीरा जस्यानुशोचन्ति वने ग्रामो निवासिनः वस्तो वस्तो एको वने क्वचित् विचिन्वन् प्रियमात्मनः ददर्शो कूपे पतितां सकर्मो वसोगामजम् तस्या उद्धरणोपायं वस्तु कामे विचिन्तयन् वेदत्तो तीर्थम् उद्धृत्तो विषानाग्रेण रोदसि स उत्तीर्यो कूपात् सुश्रोणीतमेव चकमे किल तयावृतं समुद्भिक्षो बहवो अजहा कान्तो कामिनी पीवानं स्म श्रूलं पृष्ठं मीडांसं जाभोकोविदं स एको अजो वृषहस्तासं बहुवीनं हृतिवर्धनः रेमे कामो गृहग्रस्तो आत्मानं न अबुद्धत तमेव पृष्ठोत्तमया रमो मानं मजान्यया तमेव पृष्ठोत्तमया रमो मानम् अजान्नया बिलक् तमेव पृष्ठोत्तमया रमो मानम् अजाम अन्नाया बिलक्षो कूपो संविघ्ना नामृषद् वस्तु कर्म तत् त्वं दुर्हीदं सुहृद्रूपं कमीनं क्षणो सौहृदम् इन्द्रियारामम् उत्सृज्य स्वामिनं दुःखिताजजौ सोऽपि चानुगतः स्त्रैणः कृपणस्त्वां प्रसादितुं कुर्वन् इड्बिडाकारं नाशकनत्पथि सन्धितुं तशु तत्रोदीयः कश्चिद् अजासाम्यम् इच्छन्नृषा तशु तत्रोदीयः कश्चिद् अजासाम्यम् सम्मच्छिन्नदृशा तस्यो तत्रोदीयः क्वचित् अजासाम्यच्छिन्नदृशा लम्बन्तं वृषम्भुयः सन्दधि अर्थायजोगवित् संवृद्धो वृषणः सोऽपिः अजया कूपलब्धया कालं बहुतीथं भद्रे कामैर्नाद्दापितुष्यति तथाहं कृपणः शुभ्रु भवत्याः प्रेमजन्तितः आत्मानं नाभिजानामि मोहितस्तव मायया यत् पृथिव्यां ब्रूहिजवं हिरण्यं पशवः स्त्रियः न दुह्यन्ति मनः प्रीतिं पुंसः कामो हतस्यते न जातु कामः कमानम् उपभोगेन सम्मति हविषा किष्मो बत्मेव भूयो एवाभिवर्धते तदा न कुरुते भावं सर्वभूतेषु अमङ्गलं समदृष्टेस्तदा पुंसः सर्वः सुखमयादिशः या दुस्तैया दुर्मतिभिर्जिज्योतो जिज्योति तां तृष्णां दुःखो निवहं शर्मो कामोद्रुमतो त्यजेत् मात्रा शास्त्रा दुहित्रा वा न विविक्ता स न भवेत् बलवान् इन्द्रियग्रामो वित्तांशमपि कर्षति पूर्णं वर्षोसहस्रं मे विषयान् सेवतु असकृत्
तथापि चानु सवनम तृष्णा तेषु उपजायते तस्माद् तस्माद् एता अहम् त्यक्ता ब्रह्मण्य अधाय मानसम निर्दन्दो निरहंकारश्चराम चरिष्यामि मृगैषः दृष्टं श्रुतं असद्बुद्ध्या नानुद्धायत्न संदिशेत् संसृतिंचात्मो नासंचो तत्रो विद्वान् स आत्मोद्रिक् इत्युक्ता नाहुषो जायम तदीयम् पुरवे वयः दत्या स जरसम तस्माद् आददे विगत स्पृह दिशि दक्षिण पूर्वाश्याम द्रुह्यम दक्षिणतो जदुम प्रतिच्याम तुर्वशुम चक्रे उदिच्याम मनुमिश्परम भूमंडलम सर्वस्व पुरु मरहत्तमं विशाम विशाम भूमंडलस्व सर्वस्य पुरुम अरहत्तमं विशाम अभी सिचाग्रो यांस्तस्य वशेस्तापो बनम जजु आशेवीतम वर्षो पुगानो सरोवर्गम विषये सुषा क्षणेन मुमुचे नीडम जातपक्षो इवोद्दियः स तत्रो निर्मुक्तो समस्त संगो आत्मानुभूत्या विधूतो त्रिलिंगेन तिलिंगः परे अमले ब्रह्मणि वासुदेवे लेभे गतिं भागवतीं प्रतीतः श्रुत्या गाथां देवो जाने मेने प्रस्तोभोमात्मनः स्त्री पुंसो स्नेहो वक्लव्यात् परिहासो मिवेरितम् सा सन्निवासं सुहृदं प्रापयामिव गच्छतां विज्ञायेश्वरो तंत्रानं माया विरोचिता विरोचितं प्रभु सर्वतो संगमुत्सृज्यो स्वप्नोपमेन भार्गवी कृष्णे मनः समावेशो व्याधुनत् लिंगमात्मनः नमस्तुभ्यं भगवते वासुदेवायो वेधसे सर्वो भूताधिभासायो शान्तायो बृहते नमः इति श्रीमद्भागवजी महापुराणे परमहंससंहितायां वैयासिकचा नवमस्कन्दे जजातं नामैकनोविंशोऽध्यायः समाप्तः अथो श्रीमद्भागवजी महापुराणे परमहंससंहितायां वैयासिकचां नवमस्कन्दे विंशोऽध्यायः प्रारम्भः श्रीभद्रायण उवाच पुरर्वंशं प्रवक्ष्यामि यत्रो जातो असि भारत यत्रो राजर्षयो वंशा ब्रह्मो वंशाश्च जगिरे जन्मेजयो हि अभूत्पूरो प्रचिन्वांस्तत्सुतस्ततः प्रवीरो अथो मनसूर्वै तस्माच्चारूपो दो अभवत् तस्माच्चारूपो दो भवत् तस्यो शुद्दूरभूत् तस्यो शुद्दूरभूत् पुत्रः तस्माद् बहु गवहस्ततः संयातिः तस्याहं जाति रुद्राश्वस्तत्सुतः श्रुतः रीतेयुस्तस्यो कक्षेषु स्तण्डिलेषु कृतेयूकः जलेषु सन्नतेयुश्च धर्मो सत्तो व्रतेरय बतेर्वयः बतेर बतेरयव रितेयुस्तस्यो कक्षेषु स्तण्डिलेषु कृतेयूकः जलेषु सन्नतेयुश्च धर्मशत्रो बतेरयव रयव दशैते दशैते अप्सरसः पुत्रा वनेषुश्च च अवमः श्रितः घृताच्चामिन्द्रियान्नेव मोक्षस्य जगदात्मनः रितेयोर्रन्ति नावभूत् त्रयः तस्यात्मजा निपो सुमोतिर्धुवो अप्रतिरथः कन्यो अप्रतिरथात्मजः तस्यो मेधातिथि तस्मात् प्रस्कन्याद्या दियातयुः पुत्रो अहुत् सुमतेरेभिः
दुष्मन्तो दुष्मन्तो तत्सुतो मतो दुष्मन्तो मृगयाम जातो कन्याश्रम पदम गतु तत्तासीनाम सप्रवाया मंडयन्तीवो रमामिवो रमामिवो विलक्ष्य सद्दो ममुहे देवो मायामिवो स्त्रियं बभासे तं बरारोहं भटैर्कतिपयैर्वितः तद्दर्शनो प्रमोदितः संनिवृत्त परिश्रमः प्रपच्चो काम संतप्तो प्रहसन सखनया गिरा कास्तम कमलोपत्राक्षी कस्यासी हृदयंगमे किं शित चिकीर्षितम तत्त्वत्रो भवत्या निर्जने वने व्यक्तम राजन्न तनयाम वेद्मि अहम त्वाम सुमद्धमि नहि चेतः पौरवानम अधर्मे रमते कचित श्री शकुंतलो वाच विश्व मृत्वात्मजैवाहं त्यक्त्वा मेनो मेनो कया बने वेदोस्तद् भगवानो कन्यो वीरो किं करवामति अश्यतां हि अरविन्दाक्षो गृज्यतां अर्हणञ्च न भूयतां सन्ति निवारा उष्यतां यदि रोचते श्री दुष्मन्तो वाचो उपपन्नमिदं शुभ्रु जातायः कुशिकान्वये स्वयं हि वृणते राज्ञां कन्यकः सदृशं वरम् ओम इति उक्ते यथा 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 धर्मम् उपूजे मे शकुन्तलां गान्धर्वविधिना गान्धर्वविधिना राजा देशकालो विधानवित् अमोघभिर्जो राजर्षिर्महिष्यां बीजम आदधे स्वभूते स्वपुरम जातः कलेना सूतसा सूतम कन्यः कुमारस्य चक बने चक्रे समुचितः क्रियः बध्या मृगन्धं तरसा क्रीडति स्म सबालकः त्वं दुरत्तायो विक्रांतमादायो प्रमोदोत्तमा हरेर अंशांशो संभूतम भर्तर रंतीकम आगमत जदानो जगृहे राजा भार्जो पुत्रौ अनिंदितौ सिन्नतां सर्वभूतानां खे बाग आहा शरीरीणि माता भस्ता पितुः पुत्रो जेनो यातः स एव स भरस्वपुत्रं दुष्मन्तो मावमंस्ता शकुन्तलां रेतोधा पुत्रो नयति नरदेवजमक्षयात् तञ्चासो धाता गर्वस्यो सत्यम् आहु शकुन्तला पितर्युपरति सोऽपि चक्रवर्ती महायशः महिमा गीयते तस्यो हरिरंशो भुवो भुवि चक्रं दक्षिणहस्ते अस्य पद्मकोशो अस्य पादयो ईजे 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 महाभिषेकेन सो अभिषिक्तो अधिराडिभु पंचो पंचाशता मे पंचो पंचोशता मे धोईर पंचो पंचोशता मे धोईर गंगायम अनुबाजिभि मामोतेयम पुरोधायो जमुनाम ओनु च प्रभु अष्टोशतो अष्टो सप्तति मेध्यास्वानो बबन्धो प्रदादवशु प्रददादवशु आभरतस्य हि दोष्मन्ते रग्नि साची गुणे चितः सहस्रो सहस्रो बद्धोशो यस्मिनो ब्राह्मणा गा विभेजिरे त्रयः त्रिंशत् शतम् हि असानुबध्या विस्मापयन्निपान् दोष्मन्ति रक्तगात्मायां देवानं गुरुमाजजौ देवानं गुरुमाजजौ मृगानो शुक्लोद्दतः कृष्णानो मृगानो शुक्लोद्दतः कृष्णानो हिरण्येन परिवृतानो अदात् कर्मणि मश्नारे
Nijutani chaturdasha bharatasya mahatkarmo bharatasya mahatkarmo na purve na parinipaha naiva purnaivo prapshanti bahubhyam tridivam yatha kirato kirato hunano javanano pondrano kankano shachan chakano Abrahmano, Nipanscha, Ahano, Lechano, Digvijay, Akhilano, Jitva, Purasura, Devano, Je, Rasokasansi, Bhejire, Devastriyo, Orasam, Devastriyo, Orasam, Nitaha, Pranivhi, Puroraharat, Punoraharat, Jitva, Purasura, Devano, Je, Rasokasansi, Bhejire, Devastriyo rasamnitaha pranivihi punoraharat sarvanu kamanu duduhutu prajanam tashorodhasi samastrino samastri navosahasrir dikshu chakram avartayat sa samlalu loko palaksham aisarjam adhirato sriyam Chakranchas Kalitam Pranan Mrisheti Upura Ramaha Tashasana Tashasana Nripo Vaidharbo Patni Patnastrisho Sushanmata Jognus Tago Vayat Jognus Tago Vayat Putrano Nanu Rupa Iti Idite Tasaivam Vitathe Bangse Tasaivam vitathe bhansi tad artham jajato sutam marut somena marutu bharadrajam upadadu antarvatnyam bhatri patnyam maithunayo brihaspatihi prabhitto barito garbham swapta pirjam upasrijat tvam Taktu kama, tam taktu kama, mamatam, bhartur stago vishankitam, namo nirvachanam, namam anirvachanam, tasho slokam enam, surajagyu, mure bharo, bharadrajamimam, bharadraja brihaspati, yato, Jadukta Pitaru Bharadrajahas Tatahastu Ayam Chodomana Surairivam Matya Bikatha Matmajam Basri Janmorutu Abhibhavam Dattu Aham Bitathe Anvaye Iti Srimad Bhagavati Mahaprabhu Paramahansa Sangitayam Vaiyasikchan Navamaskandhe Puru Vangsho Kitani Vingsho Oddhayah Samaptah अतः श्रीमद् भागवत जी महापुराणे परमहंस संहितायां वैयासिक्यां नवमस्कन्धे एको विंशो अध्यायः प्रारम्भः शिशुकुवाच वितथस्य सूतात् मन्नोर्बृहत् क्षत्रो जयस्ततः महावीर्यो नरो गर्गः संस्कृतिस्तु नरात्मजः गुरुश्च रन्ति देवस्य Sankriti Pandunandana Ranti Devasya Mahima Iha Amatra Chagiyati Biyat Vittasya Dadatu Labdham Bhavukshataha Niskinchanasya Dhirasya Shukutumbasya Siddhataha Vaitiyur Ashto Chatyarinshat Ahani Apivataha Kila Ghrito Payaso Sangyavam Toyam Prato Rupostitam Kricho Prato Kutumbasho Kuttidabhyam Jato Befato Atithir Brahmanaha Kali Bhaktu Kamaso Chagamat Tasmesh Sangyavayat So anyam adrito sradhayanitaha harim sarvatro sampasyan sa bhuktya prajajodija atha anyo bhakyo manasu vivaktasya mahipatihi vivaktyam bhavajat tasme brishalayo harim smaran
जाति शुद्री तम अन्नो अगाध अतिथि स्वभिवृत राजन मे दियताम अन्यम स्वगणायो भुभुक्षते स आदृत्वा स आदृत्वा अवशिष्टम जद बहुमान पुरस्कृतम तच्च दत्या नमश्चक्रे सभ्यो स्वपतये विभु पानीय मात्रम मुच्छेषम तच्चैको परितर्पणम पाश्योतो पुष्पुक्कशो अपगयात अपोदेहि अशुभाय मे तस्योतम करुणां वाचो तस्योतम तस्योतां करुणां वाचं निशम्मो विपुलोश्रमं कृपया भीषो संतप्तो इदम् आह अमृतं वचः न कामये अहं गतिमीश्वरात् पराम अष्टाधि युक्तम अपुनर्भवम् वा न कामये अहं गतिमीश्वरात् पराम अष्टधीर युक्तम अपुनर्भवम् वा आर्तिम प्रपद्ये अखिल देहोभायम् अंतःस्थितो येन भवन्ति अदुक्षा खुत्तीटो श्रमो गात्रो परिभ्रमश्च दैन्यं क्लमः श्लोको विषादमोहा सर्वे निवृत्त्वा कृपणस्यो यन्तोर्जिजीविषोर् जीवो जलार्पणात्मे इति प्रभाष्यो पानीयं म्रियमानः पिपासाय पुक्काशय अदात् पुक्कोशायदात् अधीरो पुक्कोशाय अदाधीरो निसर्गो करुणो निपो तस्यो त्रिभुवनाधीशः तस्यो त्रिभुवनाधीशः फलदा फलमिच्छताम् आत्मनम् दर्शयाञ्चक्रूर् माया विष्णु विनिर्मिता सवैतेभ्यो नमस्कृतो निस्सङ्गो विगतस्पृहो वासुदेवी भगवती भक्त्याश्चक्रे मनः परम् ईश्वरावलम्बनम् ईश्वरालम्बनम् ईश्वर आलम्बनम् चित्यम् कुर्वतु अनन्नो राधसो मया गुणमयी राजन् स्वप्नवत् प्रत्तोलीयतु तत्प्रसंज्ञानुभावेन रन्ति देवानुवर्तिनः अभवन् योगिनः सर्वे नारायण परायणः गर्गाच्छिनिस्ततु गार्गोः खत्रात् ब्रह्मो झवर्ततो दुरितक्षयो महावीर्यात् तस्यो तर्यारुणी कविः पुष्करारुणी रीति अत्रो जे ब्रह्मणो गतिङ्गतः बृहत्खत्रस्य पुत्रो अभूत् हस्ति यद् हस्तिनापुरम् आजोमीडो दिमीडश्च पुरुमीडश्च हस्तिनः आजोमीडस्यो वंशासु प्रियो मेधादयो दियः अजोमीडाद्बृहद्दिषु तस्यो पुत्रो बृहद्भनु बृहत्कायस्ततः तस्यो पुत्रः आसीत् जयद्रथः तत्सूतो विषादस्तस्यो सेनो हितो समायतो तत्सूतो विषादस्तस्यो सेनो जीतं समायतो रुचिरास्मो दृढोऽहनुः काश्यो वस्स्य तत्सुतः रुचिराश्वसुतः पारो पृथुसेनस्तदात्मजः पारस्यो तनयो नीपस्य अस्यो पुत्रो शतं तु अभूत् सकृत्वां शुको कन्यां ब्रह्मोदत्यम् अजीजनत् योगी स गोभिर्भार्यायं विश्वक्सेनम् अधात्सुतम् जैगीषव्योपदेशेन योगोतन्त्रं चकारः उदकसेनः स्ततोस्तस्माद् भल्लाटो बार्हिदीशवा जोबीनरो दिमीडस्य
Kriti mang stat sutaha sitaha namna shatadhriti stasho dido nemi supasakit suparshat sumati stasho putraha sannati mang stataha kriti hiranyo navad jo yogam prapo jagusma shat sanghita pracho Shanmang boi nipoyo nipoyo grayu grayu das tataha tasho khema su biro atho su birasya ripunjayo tato bahurato namo purumiro aprajabhavat nalinyam anulinam ajomirasya Nalinyam ajamiraso nilaho santi histu tatsuta shanti sutanti stat putra santi su shanti shanti su shanti histat putra purujo orko orko hostatu abhavat bharmasho stanayastasu panchasano madugaladayo javinaru brihat Bihad Vishwaha Kampillo Sanjayo Suta Bharmasyo Praho Putra Me Panchanam Rakshanayohi Vishayanam Amalomime Vishayanam Malomime Iti Pancholo Sangita Madugalat Brahmo Nipritvam Gotram Mogallo Sangitam Mithunam mudgalat bharmat dibodasah pumanabhut ahalya kanyaka yasyam satanandastu gautamat tasho satto dhritihi putro dhenurvedo visharadah saradbangstat putro yasmat urvoshi darshanat kila sarahastam vi apatat reto mithunam samabhut subham Tadrishta Kripaya Grinyat Shantonur Mrgayamscharan Kripaha Kumaraha Kanyacha Drono Patno Patni Abhavat Kripi Iti Srimad Bhagavati Mahaprani Paramahansa Sangitayam Vaiyasiksham Navameskandhe Bharata Vamsanuvarnane Eko Vingsho Uddhayah Samaptaha Atho Srimad Bhagavati Mahaprani Paramahansa Sangitayam Vaiyasiksham Navamaskandhi Davingsho Odhayaha Pranambaha Si Sukubacho Mitrayuscha Dibu Dasat Chabanostat Sutonipo Sudasaha Sahodeva Atho Somako Yantu Janmakrit Tasho Putra Shatam Tesham Javaniyano Prishataha Sutaha Tasmat Drupado Jagye Sarabu Shampat Samannitaha Drupadat Drupadi Tasho Dhrishto Dumna Dayusutaha Dhrishto Dumna Dhrishto Ketur Bharmo Panchalaka Ime Jo Ajomida Sutehi Anno Rikshaha Sangbaranustataho Tapatyam Surjo Kanyayam Kurukhetrapatihi Kuruhu Parikshi Su Dhanur, Jannur, Nishedhasya, Kuroshutaha, Suhotro, Abhut, Sudhanu, Yaschabbanu, Atho, Tato, Kriti, Suhotro, Abhut, Sudhanu, Yaschabbanu, Atho, Tato, Kriti, Basuhu, Tasho, Uparichare, Brihadrato, Mukhastataho, Kushambo, Matso, Pratyagras, Chedit, Chedipadyascha Chedipa Brihadrathat Kushagro Abhut Rishavastasyo Tatsutaha Jagye Satyo Hito Apatyam Pushpa Bangs Tatsuto Juhu Annaswapi Bharyayam Sakalede Brihadrathat Je Matra Bahirut Sishte Jarayachavi Sandite Jivu Jiveti Kidanta Jarashandhu Abhavatsuto Tatascha Sahodeva Abhut
सोमार्पीषत ततश्चो सहोदेव अहुत सोमार्पीर्जत ततश्च सहोदेव अहुत सोमार सोमापीर यत सुतस्रवः परीक्षीन परीक्षी रणपत्तो अहुत सुराथो नावजान्नवः ततो विदुरतस्तस्मात् सर्वो सार्वभौमस्ततो अभवत् जयो सेनस्तत्तनयो राधिको अतो अजूतान्मभुक् ततश्चाक्रोधोनस्तस्मात् देवातिथिरमुश्च ऋक्षस्तस्यो दिलीपो अभूत् प्रतीपहस्तस्थो चात्मज देवापि शान्तोनस्तस्यो बाल्लीको इति चात्मजः पितृराज्यं परित्यज्यो देवापि स्तु वनं गतः अभवत् शान्तोनुराजा अभवत् शान्तोनुराजा प्राणहाभीष संयुतः अभवन् शान्तोनुराजा प्राण महाभीष संयुतः जं जं कराभ्यां स्पृशति जीर्णं यौवनम् एति स शान्तिम् आप्नोति चैवाग्रं कर्मणा येन शान्तनु समादादशो तद्राज्ये न बवर्षो जदा विभुः शान्तोनुर्ब्राह्मणैरुक्तः परिवेत्ता अयम् अग्रभुक् राज्यं देहि अग्रजाय आसु पुरोराष्ट्रो बिवृद्धये एवम् उक्तो द्विजैर्ज्येष्ठं छन्दयमासु सो अववृत् तन्मन्त्री प्रहीतैर्विप्रैर्वेदाद् बिभ्रंशितो गिरा वेदो बादाति बादानो वै तदा देवो बवर्षः देवापिर्जोमस्तायो कलापग्राममाश्रितः सोमो वंशे कलौ नष्टे कृताद्दौ स्थापयिष्यति बाल्लीकात् सोमदत्त अभूत् भूरिस्रवास्ततः शल्यश्च शान्तनोरासीत् गंगायां भीष्मो आत्मवान् सर्वो धर्मविदां श्रेष्ठो महाभागवत कविः वीरो जूथाग्रणिर्जेनो रामो ओपि युधि तोषितः शान्तो नोर्दास्यो कन्यायां यज्ञे चित्राङ्गदः श्रुतः विचित्रबीजश्चावरजो नाम्ना चित्राङ्गदो हतः जस्याम पराशरात् साक्षात् अवतीर्ण हरेः कला वेदो गुप्त मुनिः कृष्णो यतो अहम् इदमध्यगाम हित्वा स्वशिष्यानो पैलादीनो भगवान् भद्रायणः मह्यं पुत्रायो सन्तायो परं भुज्यम् इदं जगौ विचित्रबीजो अथो उबाहो काशीराजसुते बलात् स्वयंवरात् उपानीते अम्बिका अम्बालिके उभे तयोरासक्तो हृदयो गृहीतो जक्षनामृतो क्षेत्रे अप्रजस्व वै भ्रातुर्मात्रोक्तो बाद्रायणः धृतो राष्ट्रस्य पाण्डुञ्च विदुरञ्चापि अजीजनत् गांधार्यं धेतो राष्ट्रस्य यज्ञे पुत्रो शतं निपो तत्रो दुर्योधनो ज्येष्ठो दुःशला चापि कन्नका शापात् मैथुनो रुद्धस्य पाण्डुः कुन्त्यां महारथः जाता धर्मा नीलेन्द्रभ्यो युधिष्ठिरं मुखास्त्रयोः नोकुलः सहदेवश्च माद्रां नाशत्तत्स्रयोः द्रौपद्यां पञ्चभ्यो पुत्रास्ते पितरो अभवन् युधिष्ठिरात् प्रतिबिन्दः श्रुतोसेनो वृकोदरात् अर्जुनात् श्रुतकृतिस्तु
शतानिकस्तु नाकुलिहि सहोदेवसुतो राजन् सुतकर्मा तथा अपरे युधिष्ठिरात्तु पौरव्यां देवको अथो घटोत्कचो भीमो सेनात् हिडिम्बायां काल्यां सर्वोगतहस्ततो सहोदेवात् सुतोहोत्रस्तु विजयासुतो पार्वती करेणुमत्या नकुलो नरो मित्रं यथार्जुनः इरावन्तम् उलुप्याम्बै सूतायं बब्रुवाहनं मणिपुरपतेः सोऽपि तत्पुत्रः पुत्रिका सुतः तवोतातः सुभद्रायम् अभिमन्यो रजायतो सर्वातिरथो रथोजित वीरो उत्तरायम ततो भवान परीक्षिणेषु कुरुषु द्रोणेर ब्रह्मास्त्रतेयसा त्वं च कृष्णानुभावेन सजीवो मोचितो अंतकात् तवे मे तनयास्तातु जन्मे जयो पूर्वकः श्रुतोसेनो भीमोसेनो उग्रसेनश्च बीर्जवान् जन्मे जनमे जयस्त्वां विदित्वा तक्षकात् निधनं गतं सर्पान् वै सर्पो जागग्नौ स हस्यति ऋषयान्वितः कालोषेयं पुरो अधात् तूरं तुरगमे दुराट् समन्तत् पृथिवीं सर्वां जित्वा यक्षसि चाद्धरि तस्यो पुत्रः शतानिको जाग्यो बल्क्यात्रयीं पठन् अस्त्रज्ञानं क्रियाज्ञानं शौनकात् परोमेष्वति सहस्रानिकोस्तत्पुत्रः ततश्चैवाश्वमेधज असीम कृष्णस्तस्यापि नेमिश्चक्रस्तु तत्सुतः गजाहवे हते नद्या कौशाम्ब्यां साधु वत्सति उक्तस्ततश्चित्रो रतस्तस्मात् सुचिरथो सुत तस्माच्च वृष्टिमांस्तस्यो सुषेणो अथो महीपतिः सुनीथोस्तस्यो भोविता निचक्षुर्यत् सुखी नलः परिप्लवः सुतस्तस्माद् मेधावी सुनयात्मजः नृपञ्जयस्ततो दुर्वस्तिमितः तस्माद् जनिष्यति तीमेर बृहद्रथः तस्माद् छतानेकः सुदासजः शतानेकात् दुर्दमनः तस्यापत्वं महीनरः दण्डोपानिर्निमित्तस्य क्षेमको भविता यतः ब्रह्म क्षत्रस्य वैर्जोनिर्वंशो देवर्षि सत्कृतः क्षेपकं प्राप्यो राजानं संस्थां प्राप्स्यति वै खलु अथो मागधो राजनो भविनो जे वदामि ते भविता सहोदेवसो मार्जारिष्वत् श्रुतोस्रवः ततो युतायुः तस्यापि निरो मित्रो अथो तत्सुतः सुनक्षत्रात् बृहत्सेन अथो कर्मजित् ततः सुतञ्जयाद् विप्रः शुचिः स्तस्यो भविष्यति क्षेमो अथो सुव्रतः तस्माद् धर्मो शूत्रः समन्ततः शुद्धुमत्सेनो अथो सुमतिः सुबलो जनिता ततः सुनीतः सत्तोयिद् अथो विश्वोयिद् यद् रिपुञ्जयोः बार्होद्रथाच्च भूपाला भव्याः सहस्रो वत्सरम् इति श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिक्यां नवमस्कन्दे शान्तनो वंशो कीर्तनं नाम द्वाविंशोऽध्यायः समाप्तः।
अतो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्यां नवम स्कंदे त्रयोविंशोऽध्याय प्रारंभ शिशुकुवाचो अनहो सभानरः भानरश्चक्षु परेक्षुश्च त्रयः सुतः सभानरात् कालो नरः सृञ्जयस्तत्सुतस्ततः जनमेजयस्तस्यो पुत्रो महाशालो महामनः उशीनरः स्थितिक्षुश्च महानशः आत्मजौ शिबिर्वरः क्रीमेर्दक्षश्चारुषोनी रोषीनरात्मजः शिबिर्वरः क्रीमेर्दक्षः दक्षश्चत्तारु उशीनरात्मजः वृषार्धवः सुवीरश्च मद्रः केकय आत्मवान् शिवेश्चत्तारो एवांस्तितिक्षश्च रुषद्रथः ततो होमो अतो सूतपा बलिः सुतपसो अभवत् अङ्गोभङ्गो कलिङ्गाद्यः शुम्भु पुनरौद्र संगीता जगिरे दीर्घो तमसो बले क्षेत्रे महीक्षितः चक्रुः सनाम्न्या विषयानो षडीमानो प्राच्यकांश्च ते खपो खलोपानो अंगतो यज्ञे तस्माद् दिवीरथस्ततः श्रुतो धर्मो रथो यस्य जग्रे चित्तो रथो अप्रजः रोमोपादो इति ख्यातः तस्मै दशो रथो शखा शान्तं स कन्यां प्रयच्छत् ऋषसिंहो उवाहुजां देवो वर्षति जं रामा आनिन्योर्हरिणीसुतं नट्टो संगीतो बादित्रैर्विभ्रमालिङ्गनार्हणि शतुराज्ञो अनपत्यस्य निरूपेष्टिं मरुत्पते प्रजाम् अदात् दशरथो जेनो लेभे अप्रजः प्रजा चतुरङ्गो रोमपात् पृथुलाक्षस्तु तत्सुतः बृहद्रथो बृहत्कर्मा बृहद्भानुश्च तत्सुतः अद्यात् बृहद्मना तस्माद् जयद्रथो उदाहितः विजयस्तस्य सम्भूत्यां ततो धृतिरजायत ततो धृतव्रतस्य विजयस्तस्यो सम्भूत्वां ततो धृतिरजायतो ततो धृतो व्रतस्तस्यो षत्कर्माधिरथस्ततः जो असौ गङ्गातटे किरन् मञ्जूजान्तर्गतं शिशुं कुन्त्यापविद्धं कानीनम् अनपत्तो अकरत्सुतम् वृषसेनः सुतःस्तस्य कर्णस्य जगतीपते द्रुज्यश्च तनयो बभ्रुः सेतुः स्तस्यात्मजस्ततः आरब्धस्तस्य गन्ध्यारस्तस्य धर्मस्ततो धृतस्य दुर्मदःस्तस्मात् प्रचेतः प्राचेतसं सतम् आर्म्लेच्छाधिपतयो अभूत् नुदीक्षिं दिशोमाश्रितः म्लेच्छाधिपतयो अभूत् उदीक्षिं दिशमाश्रितः तुर्वोषोश्च सुतो बह्नेर्भर्गो अथो भानुमानो त्रिभानुस्तत्सुतो अस्यापि करन्धम् उदारधि मरुत्तहस्तत्सुतो त्रिभानुस्तत्
सूतो अशापि करंधम उदारधि मरुत्तहस्तत्सूतो अपुत्रः पुत्रं पौरोवन अन्वाभूत दुमंतः स पुनर्भेजे स वंशं राज्योकामुकः जजातेर ज्येष्ठपुत्रस्य जदुर्वंशं नरर्षव वर्णयामि महापुण्यं सर्वपापहरणिनां यदुर्वंशं नरः श्रुत्या सर्वपापैः प्रमुच्यते तत् यत्रावतीर्ण भगवान् परमात्मा नराकृतिः यदुः सहस्रजित् कृष्टानोलो परिकृष्टानोलो रिपुरिति श्रुतः जत्रावतीर्णो भगवानो परमात्मा नराकृतिः यदहो सहस्रजित् क्रोष्टानलो रिपुरीति श्रुतः चत्यारहो सुनवहस्तत्रो सतोजित् प्रथमात्मजः महाअहो महाअहयो रेणुहयो हैहयश्चेति तत्सुतः धर्मस्तु हैहयसुतो नेत्रः कुन्तो पीता ततः ततः सो अंजीरभवत् कुन्तेर् महिष्मान् भद्रसेनकः दुर्मदो दुर्मदो भद्रसेनस्य धनकः क्रीतो विरिजसु क्रीताग्नि क्रीताग्नि कृतवर्मा क्रीताग्निः कृतवर्मा च क्रीतौजा धनकात्मजः अर्जुनः कृतो वीर्यस्य सप्तो दीपेश्वर अभवत् दत्तात्तेयाद् हरिरंशात् प्राप्तो योगो महागुणः न नूनं कातो बीजस्य गोतिं जास्यन्ति पार्थिवाः यज्ञोदानो तपोयोगै श्रुतो वीर्योदयादिभिः पञ्चाशीतिसहस्राणि हि अव्याहतो बलः समः अनष्टो वित्तस्मरणो भुवजे अक्षज्य षठो वसु तस्य पुत्रसहस्रेषु पञ्चैर्वोर्ध्वरितामृधे तस्य पुत्रसहस्रेषु पञ्चैर्वोर्वरितामृधे जयोद्धजः सुतोसेन वृषभो मधुरुर्जितः जयध्वजात् तालो जङ्घ्यहस्तस्य पुत्रशतं तु अभूत् खत्रं जत्तालो जङ्घ्याख्यं मोर्वते अजो अपोसंहृतं जयध्वजात् तालो जङ्घ्यहस्तस्य पुत्रशतं तु अभूत् खत्रं जत्तालो जङ्घ्याख्यं मौर्वो तेजो अपोसंहृतं तेषां ज्येष्ठो वितिहोत्रो व्रीषिः पुत्रो मधुःश्रितः तस्यो पुत्रो शतं तु आसीद् वृषिज्येष्ठं यतो कुलं माधवो वृषयो राजन् जादवाश्चेति संहितः माधवा वृषयो राजन् जादवांश्चेति संहितः जदुपुत्रस्य च क्रोष्टो पुत्रो वृजिनो वांस्ततः सा अहितो हतु विषादगुर्वै तस्य चित्रो रथहस्ततः शतो बिन्दुर्महायोगी महाभागो महानभूत् चतुर्दशो महारत्नश्चक्रोवर्ती अपराजितः तस्य पत्नी सहस्राणां दशानां सुमहायशः दशोलक्षसहस्राणि पुत्राणां तासु अजीजनत् तेषां तु षठो प्रधानानां पितुस्रवसो आत्मजः धर्मो नाम उशना तस्यो हयमेध शतस्य षाठ तत्सूतो रुचकस्तस्य तत्सूतो रुचकस्तस्य पञ्चासन्यात्मजाशृणु पुरोजित रुक्मो रुक्मेषु पृथुजं पृथुजं अघो मघुसंहितः जाम अघस्तु अप्रजो अपि अन्यां भार्यां सैव्यापतिर्भयात् नाविन्दत् चक्रो भवनात्
भोज्याम कन्याम महारशित रथस्थाम रथस्थाम तान निरीक्षा हो सव्यापति ममर्षिता केयम कुहको मत्स्थाना केयम कुहको मत्स्थानम रथो मारो पीतेति वै सुष्णा तवोति अभिहिते स्मयन्ति पतिम अब्रवीत अहो बंध्या अहो बंध्या अशपत्नी च सुष्णा मे जुज्जते कथम जनिष्यति जम्राज्ञी तस्येयम् उपोजुज्यते अन्नोमदन्त तद् विषेद देवा अन्नोमदन्त तद् विषेद देवा पितर एव च शैव्यागर्भं मदत्काले कुमारं सुशुभे शुभं स विदर्भ इति प्रोक्तो उपजेमे सुष्णां सतीम् इति श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिकचान नवमे स्कन्धे यदुवंशो कथनी त्रयोविंशो अध्यायः समाप्तः। अथो श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिकचान नवमे स्कन्धे चतुर्विंशो अध्यायः प्रारम्भः। श्रीसुकुवाच तस्यां विदर्भो अजनयत्पुत्रौ नाम्ना कुशक्रथौ तृतीयं रोमोपादंचो विदर्भो कुलनन्दनं रोमोपादसुतो बभ्रो कृतिरजायतः उशिकहस्तत्सुतः तस्माच्चेदिश्चैद्दादयो नृपः क्रथस्स कुन्तिः पुत्रो अभूत् वृषिस्तस्याथो निवृत्तिः ततो दशार्हो नाम्ना अभूत् तस्यो वोमः सूतहस्ततः जिमूतो विक्रीतिस्तस्यो यस्सो भीमो रतः सुतः ततो नवो रथः पुत्रो यातो दशो रथस्ततः जिमूतो विकृतिस्तस्यो यस्सो भीमो रतः सुतः ततो नवो रथः पुत्रो जातो दशो रथस्ततः करम्भि सुकुने पुत्रो देवो रातः तदात्मजः देवो खत्र ततःस्तस्यो मधुः कुरु वसादनु पुरुहोत्रस्त्वनः पुत्रः स्तस्यायुः सात्ततस्ततः भजो मानो भोजीर्दिव्यो वृषि देवावृधो अन्धकः पुरुहोत्रोस्त्वनः पुत्रः स्तस्यायुः सात्ततस्ततः भजो मानो भोजीर्दिव्यो वृषिर्देवावृधो अन्धकः सात्ततस्सो सुतः सप्तो महाभूयश्च मारीश भजो मानस्यो निम्लोचिः किङ्कनो धृष्टिरेवः च एकोस्वाम् आत्मोयः पत्न्याम् अन्यास्वाञ्च त्रयोः सुतः शताजिच्च सहस्राजित् अयुताजिद् इति प्रभो ब्रह्मोर्देवावृधो श्रुतहस्तयो श्लोकौ पठन्ति अमु ब्रह्मोर्देवावृधः श्रुतहस्तयो श्लोकौ पठन्ति अमु यथेव शृणुमु दूरात् सम्पश्यंस्तथान्तिकात् बभ्रुः श्रेष्ठो मनुस्वानं देवैर्देवाभृदः समः पुरुषः पञ्चोषष्टिश्च षष्ठो सहस्राणिश्चाष्टश जे अमृतत्वम् अनुप्राप्ता ब्रह्मोर्देवाभृदादपि महाभोजो अतिधर्मात्मा भोजा आसंस्तदान्मयी वृषेः सुमित्रः पुत्र अभूत् युधाजिच्च परन्तप सिनिः स्तस्यासनमित्रस्य निघ्नो अभूत् अनमित्रतः शत्राजितः प्रसेनस्य निघ्नस्वाथाशोतुसुतौ
अनमित्रो शुतु जो अन्यः सिनिहिस्तस्यो च शतकः जुजुधानः शात्तोकीर वै जयन्तस्यो कुनिस्ततः जुजुधानः जुजुधानः शात्तोकीर वै जुजुधानः शात्तोकीर वै जयन्तस्य कुनिः स्ततः जुगन्धरो अनोमित्रस्य वृषिः पुत्रो अपरस्ततः सफल्क सफल्कश्चित्रो रथस्य गान्धिन्यास्तु सफल्कतः सफल्कश्चित्रो रथस्य गान्धिन्यास्तु सफल्कतः अक्रूरो प्रमुख आसनो पुत्रा द्वादशो विश्रुतः आसंज्ञः सारो मेयश्च मृदुरो मृदुविद्गिरिः धर्मो वृद्धः सुकर्मा च खत्रुपेक्षो अरिमर्दनः शत्रुघ्नो गन्धो मादस्यो प्रतिबाहुश्च द्वादश तेषां शस्या सुचाराख्या द्वौ अवक्रूरसूतोऽपि तेषां शस्या सुचाराख्या द्वौ अवक्रूरसूतोऽपि देवो बानुपदेवस्य देवो बानुपदेवस्य तथा चित्रो रथात्मजा पृथुर्विदुरथाद्दास्य बहवो वृषीनन्दनः कुकुरो भजमानस्य शुचिः कम्बलवर्हिषः कुकुरस्य श्रुतो बह्निर्विलोमातनयस्ततः कपोतो रोमा तस्यानुः सखायस्सो च तुम्बुरु अन्धकाद्दुन्दुभिः तस्माद् अविद्योतः पुनर्वशुः तस्याहूकश्चाहूकी च कन्या चैवाहूकात्मजौ देवकश्चोग्रसेनश्चत्यारु देवकात्मजः देवो बानुपदेवस्य सुदेवो देववर्धनः तेषां तेषां सस्यारः सप्तासनो धृतो देवादयो नृप शान्तिदेवो बोपोदेवा च श्रीदेवा देवो रक्षिता सहो देवा देवकी च वसुदेवो उवाहता कंसः सुनामा नाग्रोधः कंकः शङ्कुः सुहुस्तथा कंसः सुनामा नाग्रोधः कंकः शङ्कुः सुहुस्तथा राष्ट्रोपालो अथो धृष्टिश्च तुष्टिमान् उग्रसेनयोः कंसा कंसोवती कंका शूरुभू राष्ट्रोपालिका उग्रसेनो दुहितरो वसु देवानुजस्त्रियः शूरो विदुरथाद् आसीद् भजोमानस्तु तत्सुतः शिनिस्तस्माद् स्वयं भोजो हृदि कहास्तत्सुतो मतः देवो मीडः शतोधनुः कृतो वर्मेति तत्सुतः देवो मीडस्य शूरस्य मारीषा नाम पत्नी अभूत् दश्यां स जनयामासो दशो पुत्रानो अकलमसानो वसुदेवं देवभागं देवश्रवसो मानकं सृञ्जयं श्यामकं कंक्यं समीकं वत्सकं वृकं देवो दुन्दुवयो नेदूरानका यस्सो जन्मनि वसुदेवं हरिः स्थानं वदन्ति आनकदुन्दुभिं प्रीता च श्रुतो देवा च श्रुतो कीर्तिः श्रुतश्रवः राजाधिदेवी चैतेषां भगिन्यः पञ्चकन्यकः
कुंतेहि शक्षुहु पीता शूरोहि अपुत्रशो प्रिथाम अदात शापो दुर्वाससो विद्याम देवोहूतिम प्रतो पोतोर्षितात् तस्या बिर्जो परीक्षार्थम आजुहाव रुबिम सुचिः तदैवोपागतं देवं भिक्षो विस्मितो मानसा प्रत्यायार्थं प्रयुक्ता मे जाहि देव क्षमस्व मे अमोघं देवो दर्शनम् आदधे त्वयि चात्मजं जनिर्यथा न दुष्येतो कर्ताहं ते सुमध्वमे इति तस्यां स अधायो गर्भं सूर्यो दिवं गतः सद्यो कुमारः संजज्ञे द्वितीयो इव भास्करः तं सत्तायं नदीत्वे कृच्छात् लोकस्य बिभ्यति पितामहस्त्वम् उबाहु पाण्डुर्वै सत्त्वविक्रमः श्रुतो देवं तुकारुषो वृद्धो शर्मा समग्रहित यस्याम अभूत दंतो वक्रो ऋषि सप्तो दितेहे सुतः कैकेयो धृष्टो केतुश्च सुतो कीर्तिम अविन्दत संतर्दनादयोस्तस्याम पंचासन कैकेयः सुतः राजाधि देव्याम अवंतौ जयोसेनो अजनिष्ठः दमोघोषश्चेदिराजः श्रुतोश्रवो समग्रहित शिशुपालः सुतःस्तस्य कथितोस्तस्यो संभवः देवो भागस्य कंसायं चित्रो केतु बृहद्बलौ कंसो वात्यां देवस्रवसः सुवीरो इषुमांस्तथा बकः कंक्यात्तु कंकायं शत्रोजित पुरुजित तथा सृञ्जयो राष्ट्रोपालाञ्च वृषो दुर्मर्शनादिकानो हरिकेश हिरण्याक्षो शूरो भूमाञ्च श्यामकः मिश्रो केश्याम अप्सरसि ब्रिकादीनो वत्सकोस्तथा तक्षो पुष्करो सालादीनो दुर्वाख्याम ब्रिको आदधे सुमित्रार्जुन पलादीनो समीकातु सुदामनी आनकः कर्णिकायं वै ऋतु धामा जयावपि पौरोबी रोहिणी भद्रा मोदीरा रोचना इला देवकी प्रमुखाश्चासनो पत्न आनको दुन्दुभिः बलम गदम सारोथंच दुर्मोदम विपुलम ध्रुवम वसुदेवस्तु रोहिण्यां कृतादीन उपादयत् सुभद्रो भद्रबाहुश्चो दुर्मोदो भद्र एव च पौरोव्यास्तनया हि एति भूताद्या द्वादशा भवन् नन्दो उपनन्दकृतोको सूराद्या मदीरात्मजः कौशल्या केशीनं तु एकं अशूतो कुलनन्दनं रोचोनायां मतो जाता हस्तो हेमाङ्गदादयुः इलायं उरु बलकलादिनो यदु मुख्यान अजीयनत विपृष्टो धृतो देवायम एको आनकदुन्दुभिः शांति देवात्मजा राजन प्रसोम प्रसितादयुः राजन्यो कल्पो वर्षाद्या उपो देवासुतादसो वसु हंसो सुवंशाद्यः श्री देवायान्तु षठोश्रुतः
देवो रक्षितया लब्धा नवो चात्रो गदादयोः वसुदेवः सुतान अष्टौ बादधे सहोदेवया प्रवरश्रुतो मुख्यांश्च साक्षाद्धर्मो वसुनिवो वसुदेवस्तु देवक्याम् अष्टोपुत्रान् अजीजनत् कीर्तिमन्तं सुसेनञ्च भद्रोसेनम् उदारधि ऋजुं सन्मर्दनं भद्रं शङ्कर्षणं महेश्वरम् अष्टमस्तु तयोरासीत् स्वयमेव हरिः किल सुभद्रा च महाभागा तवो राजन् महि पितामही जदा जदा हि धर्मस्य क्षयो वृद्धिश्च पाप्मनः तदा तु भगवानीशो आत्मनं सृजति हरिः न हि अस्सो जन्मो हेतुः कर्मणो वा महीपते आत्मोमायं विनेश्यस्य परशो द्रष्टुरात्मनः जन्मायाचेष्टितं पुंसः स्थित्युत्पत्त्यापयायो हि अनुग्रहस्तन्निवृतेरात्मो लाभायोच्येष्वते अक्षौहिनीनां पतिभिरसूरैर्निपलाञ्चनै भुवो आक्रम्यमानाय अभारायो कृतोद्यमः कर्मण्यो परिमेयानि मनसाऽपि सुरेश्वरै सहो शङ्कर्षणश्चक्र भगवान् मधुसूदनः कलौ जनिष्यमानानां दुःखशोकतमोनुदम् अनुगृहायो भक्त्यानां सुपुण्यं व्यतोनद्यसः यस्मिन् सत्कर्णो पीयुषे यशोस्तीर्थो वरे सकृत् श्रोत्राञ्जलिरुपस्पृश्यो धुनुते कर्मवासनं भोजो वृषि अन्धोको मधुसूरोसेनो दशार्हकै श्लाघो नियेहितः शश्वत् कुरु सृञ्जयो पाण्डुभिः स्निग्धोऽस्मीतिक्षितोदारैर्वाक्यैर्विक्रमलीलया नीलोकं रमयामासो मूर्ता सर्वाङ्गो रमया जस्याननं मकरकुण्डलचारुकर्णो व्राजत् कुपोलो सुभगं सविलासुहासं नित्योत्सवं न तत्त्रिपुर्दृशिभिः पिबन्तो नार्यश्च नराश्च मुदितः कुपितः निमेश्च यातो गतः पितृगृहाद् ब्रजो मेधीत्वार्थो हत्वारिपूर्णो सुतो शतानि कृतो रुदारः उत्पाद्यतेषु पुरुषः क्रतुभिः समीजे आत्मानम् आत्मनिगमं प्रथयन् जनेषु पृथिव्यः स वै गुरुभरं खपयन् कुरूणाम् अन्तः समुत्थो कलिना जुधिः भूपोश्चाम्ब दृष्टा विधूयो विजये जयम् उद्विघस्यो प्रोच्चोद्भवाय च परं समगा सधाम इति श्रीमद्भागवत महापुराणे महापुराणे इति श्रीमद्भागवत महापुराणे परमहंससंहितायां वैयासिक्यां नवमस्कन्दे श्री सूर्यो सोमो वंशानुकीर्तने यदुवंशानुकीर्तनं नाम चतुर्विंश अध्यायः समाप्तः इति अनेन सह नवमस्कन्धः समाप्तः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् असतो मा सद्गमयो तमसो मा ज्योतिर्गमयो मृतोर्मा मृतोर्गमयो राविरावीर्मा एधि वाञ्छकल्पतरुवस्य कृपा सिन्धुभ्यो वच पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः।